श्रीजगदम्बायै नमः। एकत्रिंशोऽध्यायः। श्रीनारायण उवाच। शक्तेः उत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः स अश्रुनेत्रा स पुलका यमं पुनरुवाच। सावित्री उवाच। शक्तेः उत्कीर्तनं धर्म सकल उद्धारकारणं श्रोतॄणां चैव वक्तॄणां जन्म मृत्युजराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तिः त्वम् अमरत्वं च सर्वसिद्धित्वम् एव च श्रीशक्तिसेवकस्य एव कलां न अर्हन्ति षोडशी भजामि केन विधिना वद वेदविदम्बर शुभकर्मविपाकं च श्रुतं नृणां मनोहरम् कर्म अशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्ति नम्रात्मकन्दरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्री उवाच। तपसा धर्मम् आराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमामि अहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमामि अहं येन अन्तश्च कृतः विश्वे सर्वेषां जीविनां परं काम अनुरूपं कालेन तं कृतान्तं नमामि अहं बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयति एव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमामि अहं तपस्वी ब्रह्मनिष्ठः यः संयमी संजित इन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमामि अहं स्वात्मा रामश्च सर्वज्ञः मित्रं पुण्यकृतं भवेत् पापिनां क्लेशदः यः तं पुण्यमित्रं नमामि अहं यज्जन्म ब्रह्मण अंशेन ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तम् ईशं प्रणमामि अहम् इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमः तां शक्तिभजनं कर्मपाकम् उवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठेत् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे यमाष्टकवर्णनं नाम एकत्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वात्रिंशोऽध्यायः। श्रीनारायण उवाच। मायाबीजं महामन्त्रं प्रदत्त्वा विधिपूर्वकं कर्म अशुभविपाकं च ताम् उवाच रवेः सुतः धर्मराज उवाच। शुभकर्मविपाकात् न नरकं याति मानवः कर्म अशुभविपाकं च कथयामि निशामय नानापुराणभेदेन नामभेदेन भामिनी नानाप्रकारं स्वर्गं च याति जीवः स्वकर्मभिः शुभकर्मविपाकात् न नरकं याति कर्मभिः कुकर्मणा च नरकं याति नानाविधं नरः नरकाणां च कुण्डानि सन्ति नानाविधानि च नानाशास्त्रप्रमाणेन कर्मभेदेन यानि च विस्तृतानि च गर्तानि क्लेशदानि च दुःखिनां भयङ्कराणि घोराणि हे वत्से कुत्सितानि च षडशीति च कुण्डानि एवम् अन्यानि सन्ति च निबोध तेषां नामानि प्रसिद्धानि श्रुतौ सति वह्निकुण्डं तप्तकुण्डं क्षारकुण्डं भयानकं विट्कुण्डं मूत्रकुण्डं च श्लेक्ष्मकुण्डं च दुस्सहं घरकुण्डं दूषिकुण्डं वसाकुण्डं तथैव च शक्रकुण्डम् अश्रुकुण्डम् अश्रुकण्डं च कुण्डं च कुत्सितं कुण्डं गात्रमलानां च कर्णविट् कुण्डमेव च मज्जाकुण्डं मांसकुण्डं नक्रकुण्डं च दुस्तरं लोमकुण्डं केशकुण्डम् अस्थिकुण्डं च दुस्तरं ताम्रकुण्डं लोहकुण्डं प्रतप्तं क्लेशदं महत् चर्मकुण्डं तप्तसुराकुण्डं च परिकीर्तितं तीक्ष्णकण्टककुण्डं च विशोदं विषकुण्डकं प्रतप्तकुण्डं तैलस्य कुन्तकुण्डं च दुर्वहं कृमिकुण्डं पूयकुण्डं सर्पकुण्डं दुरन्तकं मशकुण्डं दंशकुण्डं भीमं गर्लकुण्डकं कुण्डं च वज्रदंष्ट्राणां वृश्चिकानां च सुव्रते शरकुण्डं शूलकुण्डं खड्गकुण्डं च भीषणं गोलकुण्डं नक्रकुण्डं काककुण्डं शुचास्पदं मन्तानकुण्डं बीजकुण्डं
वज्रकुण्डं च दुस्सहं तप्तपाषाणकुण्डं च तीक्ष्णपाषाणकुण्डकं लालाकुण्डं मसीकुण्डं चूर्णकुण्डं तथैव च चक्रकुण्डं वक्रकुण्डं कूर्मकुण्डं महा उल्बणं ज्वालाकुण्डं भस्मकुण्डं दग्धकुण्डं शुचिस्मिते तप्तसूचीम् असिपत्रं क्षुरधारं सूचीमुखं गोकामुखं नक्रमुखं दददंशं च गोमुखं कुम्भीपाकं कालसूत्रं मत्स्योदं कृमि तन्तुकं पांसुभोज्यं पाशवेष्टं शूलप्रोतं प्रकम्पनम् उल्कामुखम् अन्धकूपं वेदनं ताडनं तथा जालरन्ध्रं देहचूर्णं दलनं शोषणं कषं शूर्पं ज्वालामुखं चैव धूमान्धं नागवेष्टनं कुण्डानि एतानि सावित्री पापिनां क्लेशदानि च नियुतैः किङ्करगणैः रक्षितानि च सन्ततं दण्डहस्तैः पाशहस्तैः मदमत्तैः भयङ्करैः शक्तिहस्तैः गदाहस्तैः असिहस्तैः सुदारुणैः तोययुक्तैः दयाहीनैः निवार्यैश्च न सर्वतः तेजस्विभिश्च निःशङ्कैः आताम्रपिङ्गलोचनैः योगयुक्तैः सिद्धियुक्तैः नानारूपधरैः भटैः आसन्नमृत्युभिः दृष्टैः पापिभिः सर्वजीविभिः स्वकर्मनिरतैः सर्वैः शाक्तैः सौरैश्च गाणपैः अदृश्यैः पुण्यकृद्भिश्च सिद्धैः योगिभिरेव च स्वधर्मनिरतैः वापि विततैः वा स्वतन्त्रकैः बलवद्भिश्च निःशङ्कैः स्वप्नदृष्टैश्च वैष्णवैः एतत्ते कथितं साध्वी कुण्डसङ्ख्यानिरूपणं येषां निवासः यत्कुण्टे निबोध कथयामि ते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे नारायणनारदसंवादे सावित्री उपाख्याने कुण्डसङ्ख्यानिरूपणं नाम 32 सर्वं जगदम्बार्पणमस्तु। अथ 33 धर्मराज उवाच हरिसेवा रतः शुद्धः योगसिद्धः व्रती सती तपस्वी ब्रह्मचारी च न याति नरकं ध्रुवं कटुवाचा बान्धवांश्च बललेपेन यो नरः दग्धान् करोति बलवान् वह्निकुण्डं प्रयाति सः स्वगात्रलोममान अब्धं तत्र स्थित्वा हुताशने पशुयोनिम् अवाप्नोति रौद्रदग्धां त्रिजन्मनि ब्राह्मणं त्रिषितं तप्तं क्षुदितं गृहम् आगतं न भोजयति यः मूढः तप्तकुण्डं प्रयाति सः तत्र तल्लोममानं च वर्षं स्थित्वा च दुःखदे तप्तस्थले वह्नितल्पे पक्षी स सप्तजन्मसु रविवारे च संक्रान्त्याम् अमायां श्राद्धवासरे वस्त्राणां क्षारसंयोगं करोति केवलं नरः स याति क्षारकुण्डं च सूत्रमान अब्धमेव च स व्रजेत् रजकीं योनिं सप्तजन्मसु भारते मूलप्रकृतिनिन्दां यः कुरुते मानव अधमः वेदनिन्दां शास्त्रनिन्दां पुराणानां तथैव च ब्रह्मविष्णु शिवादीनां तथा निन्दापरः जनः गौरीवाणी आदिदेवीनां तथा निन्दापरः जनः ते सर्वे निरयेयान्ति तस्मिन् कुण्डे भयानके न अतः परतरं कुण्डं दुःखदं तु भविष्यति तत्र स्थित्वा अनेककल्पं सर्पयोनिं व्रजेत् पुनः देवी निन्दापर अधस्य प्रायश्चित्तं न विद्यते स्वदत्तां परदत्तां वा वृत्तिं च सुरविप्रयोः 60 वर्षसहस्राणि विट्कुण्डं च प्रयाति सः तावन्ति एव च वर्षाणि विड्भोजी तत्र तिष्ठति 60 वर्षसहस्राणि विट्कृमिश्च पुनः भुवि परकीयतडागे च तडागं यः करोति च उत्सृजेत् दैवदोषेण मूत्रकुण्डं प्रयाति सः तद् रेणुमानवर्षं च तद्भोजी तत्र तिष्ठति पुनः पूर्णशत अब्धं च स वृषः भारते भवेत् एकाकी मिष्टम् अश्नाति श्लेष्मकुण्डं प्रयाति च पूर्णम् अब्धशतं चैव तद्भोजी तत्र तिष्ठति ततः पूर्णशत अब्धं च स प्रेतः भारते भवेत् श्लेक्ष्ममूत्रपूरं चैव पूयं भुङ्क्ते ततः शुचिः पितरं मातरं चैव गुरुं भार्यां सुतं सुतां यो न पुष्णाति अनाथं च गरकुण्डं प्रयाति सः पूर्णम् अब्धशतं चैव तद्भोजी तत्र तिष्ठति ततो व्रजेत् भूतयोनिं 100 वर्षं ततः शुचि दृष्ट्वा अतिथिं
वक्रचक्षुः करोति यः हि मानवः पितृदेवाः तस्य जलं न गृह्णन्ति च पापिनः यानि कानि च पापानि ब्रह्महत्यादिकानि च इह एव लभते च अन्ते दूषिकाकुण्डम् आव्रजेत् पूर्णम् अब्धशतं चैव तद्भोजी तत्र तिष्ठति ततो व्रजेत् भूतयोनिं शतवर्षं ततः शुचि दत्त्वा द्रव्यं च विप्राय च अन्यस्मै दीयते यदि स तिष्ठति वसाकुण्डे तद्भोजी शतवत्सरं कृकलासः भवेत् सः अपि भारते सप्तजन्मसु ततो भवेत् महारौद्रः दरिद्रः अल्पायुरेव च पुंसां कामिनी वापि कामिनी वा पुमानथ पुमांसं कामिनी वापि कामिनी वा पुमानथ यः शुक्रं पाययति एव शुक्रकुण्डं प्रयाति सः पूर्णम् अब्धशतं चैव तद्भोजी तत्र तिष्ठति कृमियोनिं शत अब्धं च व्रजेत् भूत्वा ततः शुचि संताडि च गुरुं विप्रं रक्तपातं च कारयेत् स च तिष्ठति अश्रुकुण्डे तद्भोजी शतवत्सरं ततो लभेत् व्याघ्रजन्म सप्तजन्मसु भारते ततः शुद्धिमवाप्नोति मानवश्च क्रमेण यः अश्रुत्यज गायन्तं भक्तं दृष्ट्वा स गद्गदं श्रीकृष्णकुण्डसङ्गीते गुणसङ्गीते हसति एव हि यो नरः स वसेत् अश्रुकुण्डे च तद्भोजी शतवर्षकं ततो भवेच्च चाण्डालः त्रिजन्मनि ततः शुचिः करोति षटतां तत्त्वत् नित्यं सुहृदि यो नरः कुण्डं गात्रमलानां च स प्रयाति शत अब्धकं ततः स गार्धबीं योनिम् अवाप्नोति त्रिजन्मनि च शार्गालीं ततः शुद्धः भवेद्ध्रुवम् बधिरं यः हसति एव निन्दति एव अभिमानतः स वसेत् कर्णविट्कुण्ठे तद्भोजी शतवत्सरं ततो भवेत् स बधिरः दरिद्रः सप्तजन्मनि अङ्गहीनः ततः शुद्धिं लभेद्ध्रुवं लोभात् स्वभरणार्थाय जीविनं हन्ति यो नरः मज्जाकुण्डे वसे सोऽपि तद्भोजी लक्षवत्सरं ततो भवेत् च शशकः मीनश्च सप्तजन्मसु त्रिजन्मनि वराहश्च कुक्कुटः सप्तजन्मसु येणादयश्च कर्मभ्यः ततः शुद्धिं लभेद्ध्रुवं स्वकन्यापालनं कृत्वा विक्रीणाति च यो नरः अर्थलोभात् महामूढः मांसकुण्डं प्रयाति सः कन्यालोम प्रमाण अब्धं तद्भोजी तत्र तिष्ठति तस्य दण्डप्रहारं च कुर्वन्ति यमकिङ्कराः मांसभारं मूर्ध्नि कृत्वा रक्तभारं लिहेच्छुधा ततो हि भारते पापी कन्या विट्कृमिगः भवेत् षष्टिवर्षसहस्राणि व्याधश्च सप्तजन्मसु त्रिजन्मनि वराहश्च कुक्कुटः सप्तजन्मसु मण्डूकः हि जलौकाः च सप्तजन्मसु भारते सप्तजन्मसु काकश्च ततः शुद्धिं लभेद्ध्रुवं प्रधानामुपवासानां श्राद्धादीनां च सङ्गमे करोति यः क्षौरकर्मः सः अशुचिः सर्वकर्मसु स च तिष्ठति कुण्डे च नकादीनां च सुन्दरी दिनमान अब्धं तद्भोजी दण्डताडितः स केशं पार्थिवं लिङ्गं यः वा अर्चयति भारते स तिष्ठति केशकुण्डे मृत्रेणुमानवर्षकं तदन्ते यावन्तीं योनिं प्रयाति हरकोपतः शत अब्दात् शुद्धिम् आप्नोति राक्षसः स भवेद्ध्रुवं पितॄणां यः विष्णुपदे पिण्डं नैव ददाति च स च तिष्ठन्ति अस्थिकुण्डे स्वलोम अब्धं महा उल्बणे ततः सुयोनिं सम्प्राप्य कूकञ्जः सप्तजन्मसु भवेत् महादरिद्रश्च ततः शुद्धो हि देहतः यः सेवेते महामूढः गुर्विणीं च स्वकामिनीं प्रातप्ते ताम्रकुण्डे च शतवर्षं च तिष्ठति अवीर अन्नं च यो भुङ्क्ते ऋतुस्नात अन्नमेव च लोहकुण्ठे शत अब्धं च स च तिष्ठति सप्तके स व्रजेत् रजकीं योनिं काकानां सप्तजन्मसु महाव्रणी दरिद्रश्च ततः शुद्धो भवेत् नरः यो हि चर्माक्तहस्तेन देवद्रव्यम् उपस्पृशेत्
शतवर्षप्रमाणं च चर्मकुण्डे च तिष्ठति। यः शूद्रेण अभ्यनुज्ञातः भुङ्क्ते शूद्र अन्नमेव च स च तप्तः सुराकुण्डे शत अब्दं तिष्ठति द्विजः। ततो भवेत् शूद्रयाजी ब्राह्मणः सप्तजन्मसु। शूद्रश्राद्ध अन्नभोजी च ततः शुद्धः भवेत् ध्रुवम्। वाग्दुष्टः कटुकः वाचा ताडयेत् स्वामिनं सदा। तीक्ष्णकण्टककुण्डे स दत्भोजी तत्र तिष्ठति। ताडितः यमदूतेन दण्डेन च चतुर्गुणं ततः उच्चैश्रवाः सप्तजन्मसु एव ततः शुचिः। विषेण जीवनं हन्ति निर्दयः योगी मानवः। विषकुण्डे च तद्भोजी सहस्र अब्दं च तिष्ठति। ततो भवेत् नृगाती च व्रणी च सप्तजन्मसु कुष्ठी च ततः शुद्धः भवेत् ध्रुवम्। दण्डेन ताडयेत् गांहि वृषं च वृषवाहकः। भृत्यद्वारा स्वतन्त्रः वा पुण्यक्षेत्रे च भारते। प्रतप्ते तैलकुण्डे अग्नौ तिष्ठति स्म चतुर्युगं। गमां लोमप्रमाण अब्दं वृषः भवति तत्परं। कुन्तेन हन्ति यो जीवं वह्निलोहेन हेळया। कुन्तकुण्डे वसेत् सोऽपि वर्षाणाम् अयुतं सति। ततः सुयोनिं सम्प्राप्य च उदरे व्याधिसंयुतः जन्मेन एकेन क्लेशेन ततः शुद्धः भवेत् नरः। यो भुङ्क्ते च वृथा मांसलोभी द्विज अधमः। हरेः अनैवेद्यभोजी कृमिकुण्डं प्रयाति सः। स्वलोममानवर्षं च तद्भोजी तत्र तिष्ठति। ततो भवेत् म्लेच्छजातिः त्रिजन्मनि ततो द्विजः। ब्राह्मणः शूद्रयाजी च शूद्रश्राद्ध अन्नभोजकः। शूद्राणां शवदाही च पूयकुण्डे वसे ध्रुवं। यावत् लोमप्रमाण अब्दं यमदण्डेन सुव्रते। ताडितः यमदूतेन तद्भोजी तत्र तिष्ठति। ततो भारतमागत्य स शूद्रः सप्तजन्मसु। कृष्णं पद्मं च के यस्य तं सर्पं हन्ति यो नरः। स्वलोममानवर्षं च सर्पकुण्डं प्रयाति सः। सर्पेण भक्षितः सः अत यमदूतेन ताडितः। वसे च सर्पविड्भोजी ततः सर्पः भवेत् ध्रुवं। ततो भवेत् मानवश्च स्वल्पायुः दर्द्रुसंयुतः। महाक्लेशेन तन्मृत्युः सर्पेण भक्षिता ध्रुवं। विधिप्रदत्तजीव्यांश्च क्षुद्रजन्तूंश्च हन्ति यः। स दंशमशयोः कुण्डे जन्तुमान अब्दमेव च। दिवानिशं भक्षितः तैः अनाहारश्च शब्दवान्। हस्तपादादिबद्धश्च यमदूतेन ताडितः। ततो भवेत् क्षुद्रजन्तुः जातिश्च यावनी भवेत्। ततो भवेत् मानवश्च सः अङ्गहीनः ततः शुचिः। यो मूढः मधुमश्नाति हत्वा च मधुमक्षिकाः स एव गारळे कुण्डे जीवमान अब्दकं वसेत्। भक्षितः गरलैः दग्धः यमदूतेन ताडितः। ततो हि मक्षिकाजातिः ततः शुद्धः भवेत् नरः। दण्डं करोति अदण्डे च अदण्ड्ये च विप्रे दण्डं करोति च। स कुण्डं वज्रदंष्ट्राणां कीटानां याति सत्वरं। स तल्लोमप्रमाण अब्दं तत्र तिष्ठति अहर्निशं। शब्दकृत् भक्षितः तैः तु यमदूतेन ताडितः। करोति रोदनं भद्रे हाहाकारं क्षणे क्षणे। पुनः सूकरयोनौ च जायते सप्तजन्मसु। त्रिजन्मनि काकयोनौ ततः शुद्धः भवेत् नरः। अर्थलोभेन यः मूढः प्रजादण्डं करोति सः। वृश्चिकानां च कुण्डं च तल्लोम अब्दं वसे ध्रुवं। ततो वृश्चिकजातिश्च सप्तजन्मसु भारते। ततो नरश्च अङ्गहीनः व्याधिः शुद्धः भवेत् ध्रुवम्। ब्राह्मणः शस्त्रधारी यः हि अन्येषां धावकः भवेत्। सन्ध्याहीनश्च यः विप्रः हरिभक्तिविहीनकः स तिष्ठति स्वलोम अब्दं कुण्डेषु च शरादिषु। विद्धः शरादिभिः शश्वत् ततः शुद्धः भवेत् नरः। कारागारे स अन्धकारे प्राणिहन्ति प्रजाश्च यः। प्रमत्तः स्वस्य दोषेण गोलकुण्डं प्रयाति सः। स पङ्कतप्ततोयाक्तं स अन्धकारं भयङ्करं।
तीक्ष्णदंष्ट्रैश्च कीटैश्च संयुक्तं गोलकुण्टकं कीटैः विद्धः वसेत् तत्र प्रजालोम अब्दमेव च ततो भवेत् प्रजाभृत्यः ततः शुद्धः भवेत् क्रमात् सरोवरात् उत्थितांश्च नक्रादीन् हन्ति यो नरः नक्रकण्टकमान अब्दं नक्रकुण्डं प्रयाति सः ततो नक्रादिजातीयः भवेत् नक्रादिषु ध्रुवं ततः सद्यः विशुद्धः हि दण्डेन एव पुनः पुनः वक्षः शोणी स्तन आस्यं च यः पश्यति परस्त्रियाः कामेन कामुकः यो हि पुण्यक्षेत्रे च भारते स वसेत् काककुण्डे च काकैः सञ्चूर्णलोचनः ततः स्वलोममान अब्दं भवेत् दग्धः त्रिजन्मनि स्वर्णस्तेयी च यो मूढः भारते सुरविप्रयोः स च मन्थानकुण्डे वै स्वलोम अब्दं वसेत् ध्रुवम् ताडितः यमदूतेन मन्थानैः छन्नलोचनः तद्विड्भोजी च तत्रैव ततश्च अन्धः त्रिजन्मनि सप्तजन्म दरिद्रश्च महाक्रूरश्च पातकी भारते स्वर्णकारश्च सः च स्वर्णवणिक्ततः यो भारते ताम्रचौरौ लोहचौरश्च सुन्दरी स च स्वलोममान अब्दं बीजकुण्डं प्रयाति सः तत्र एव बीजविड्भोजी बीजैश्च छन्नलोचनः ताडितः यमदूतेन ततः शुद्धो भवेत् नरः भारते देवचोरैश्च देवद्रव्य अपहारकः स दुस्तरे वज्रकुण्डे स्वलोम अब्दं वसेत् ध्रुवं देहदग्धोऽपि तद्वज्रैः अनाहारश्च शब्दकृत् ताडितः यमदूतैश्च ततः शुद्धो भवेत् नरः रौप्य गव्य अंशुकानां च यः चौरः सुरविप्रयोः तप्तपाषाणकुण्डे च स्वलोम अब्दं वसेत् ध्रुवम् त्रिजन्मनि च कंसः अपि श्वेतरूपः त्रिजन्मनि जन्म एकं श्वेतचिह्नश्च ततो अन्ये श्वेतपट्टिनः ततो रक्तविकारी च शूली वै मानवः भवेत् सप्तजन्मसु च अल्पायुः ततः शुद्धो भवेत् नरः रैतं कांस्यमयं पात्रं यः हरेत् देवविप्रयोः तीक्ष्णपाषाणकुण्डे च स्वलोम अब्दं वसेत् नरः स भवेत् अश्वजातिश्च भारते सप्तजन्मसु ततो अधिक अङ्गजातिश्च पादरोगी ततः शुचि पुंशली अन्नं च यः भुङ्क्ते पुंशली जीव्यजीविनः स्वलोममानवर्षं च लालाकुण्डे वसेत् ध्रुवम् ताडितः यमदूतेन तद्भोजी तत्र दुःखितः ततश्चक्षुः शूलरोगी ततः शुद्धक्रमेण सः म्लेच्छसेवी मसीजीवी यो विप्रः भारते भुवि वसेत् स्वलोममान अब्दं मसीकुण्डे च दुःखभाक् ताडितः यमदूतेन तद्भोजी तत्र तिष्ठति तत्र त्रिजन्मनि भवेत् कृष्णवर्णः पशुः सती त्रिजन्मनि भवेच्छागः कृष्णवर्णः त्रिजन्मनि ततः स तालवृक्षश्च ततः शुद्धो भवेत् नरः धान्यादिसस्यं ताम्बूलं यः हरेत् सुरविप्रयोः आसनं च तथा तल्पं चूर्णकुण्डे प्रयाति सः शत अब्दं तत्र निवसेत् यमदूतेन ताडितः ततो भवेत् मेषजातिः कुक्कुटश्च त्रिजन्मनि ततो भवेत् वानरश्च कासव्याधियुतः भुवि वंशहीनः दरिद्रश्च स्वल्पायुश्च ततः शुचि करोति चक्रं विप्राणां हृत्वा द्रव्यं च यो जनः स वसेत् चक्रकुण्डे च शत अब्दं दण्डताडितः ततो भवेत् मानवश्च तैलकारः त्रिजन्मनि व्याधियुक्तः भवेत् रोगी वंशहीनः ततः शुचि गोधनेषु च विप्रेषु करोति वक्रतां पुमान् प्रयाति वक्रकुण्डं सः तिष्ठेत् युगशतं सति ततो भवेत् स वक्र अङ्गः हीन अङ्गः सप्तजन्मनि दरिद्रः वंशहीनश्च भार्याहीनः ततः शुचि ततो भवेत् गृध्रजन्म त्रिजन्मनि च सूकरः त्रिजन्मनि विडालश्च मयूरश्च त्रिजन्मनि निषिद्धं कूर्ममांसं च ब्राह्मणः यो हि भक्षति कूर्मकुण्डे वसेसोऽपि शत अब्दं कूर्मभक्षितः ततो भवेत् कूर्मजन्म त्रिजन्मनि च सूकरः त्रिजन्मनि बिडालश्च मयूरश्च ततः शुचि घृतं तैलादिकं चैव यः हरेत् सुरविप्रयोः
स याति ज्वालकुण्डं च भस्मकुण्डं च पादकी तत्र स्थित्वा शत अब्दं च स भवेत् तैलपाचितः सप्तजन्मनि मत्स्यश्च मूषकश्च ततः शुचि सुगन्धितैलं दात्री वा गन्धद्रव्य अन्यद् एव वा भारते पुण्यवर्षे च यो हरेत् सुरविप्रयोः स वसेत् दग्धकुण्डे च भवेत् दग्धः दिवानिशं स्वलोममानवर्षं च ततः दुर्गन्धिकः भवेत् दुर्गन्धिकः सप्तजन्म मृगनाभिः त्रिजन्मनि सप्तजन्मसु मन्तानः ततः हि मानवः भवेत् बलेन एव छलेन एव हिंसारूपेण वासति बलिष्ठश्च हरेद्भूमिं भारते परपैतृकीम् स वसे तप्तसूचिं च भवेत् तापी दिवानिशं तप्ततैले यदा जीवः दग्धः भवति सन्ततं भस्मसात् न भवति एव भोगे देहि न नश्यति सप्तमन्वन्तरं पापी सन्तप्तः तत्र तिष्ठति शब्दं करोति अनाहारः यमदूतेन ताडितः षष्टिवर्षसहस्राणि विट्कृमिश्च भवेत् ततो भवेत् भूमिहीनः दरिद्रश्च ततः शुचि ततः स्वयोनिं सम्प्राप्य शुभं कर्माचरेत् पुनः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रयां संहितायां नवमस्कन्धे नानाकर्मविपाकफलकथनं नाम त्रयस्त्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुस्त्रिंशः अध्यायः। यम उवाच चिनति जीवं खड्गेन दयाहीनः सुदारुणः नरगाति हन्ति नरम् अर्थलोभेन भारते असिपत्रे वसेसोऽपि यावद् इन्द्रः चतुर्दश तेषु यो ब्राह्मणान् हन्ति शतमन्वन्तरं वसेत् छिन्न अङ्गः संवसेत् यो स्वः अपि खड्गधारेण सन्ततम् अनाहारः शब्दमुच्चैः यमदूतेन ताडितः मन्तानः शतजन्मानि सूकरः कुक्कुटः सप्तजन्मानि शुगाल सप्तजन्मसु व्याघ्रश्च सप्तजन्मानि वृकश्चैव त्रिजन्मसु सप्तजन्मसु मण्डूकः यमदूतेन ताडितः स भवेत् भारते वर्षे महिषश्च ततः शुचि ग्रामाणां नगराणां वा दहनं यः करोति च क्षुरदारे वसेसोऽपि छिन्न अङ्ग त्रियुगंसति ततः प्रेतः भवेत् सद्यः वह्निवत्रः भ्रमन्महीं सप्तजन्म अमेध्यभोजी कपोतः सप्तजन्मसु ततो भवेत् महाशूली मानवः सप्तजन्मनि सप्तजन्म गलकुष्ठी ततः शुद्धः भवेत् नरः परकर्णं मुखं दत्वा परनिन्दां करोति यः परदोषे महाश्लाघी देवब्राह्मणनिन्दकः सूचीमुखे वसेसोऽपि सूचीविद्धः युगत्रयं ततो भवेत् वृश्चिकश्च सर्पश्च सप्तजन्मसु वज्रकीटः सप्तजन्म भस्मीकीटः ततः परं ततो भवेत् मानवश्च महाव्याधिः ततश्चुचि गृहिणां हि गृहं भित्त्वा वस्तुः स्थेयं करोति यः गाश्च चागांशमेषांश्च याति गोकामुखे च यः सः ताडितः यमदूतेन वसेत् तत्र युगत्रयं ततो भवेत् सप्तजन्म गोजातिः व्याधिसंयुतः त्रिजन्मनि मेषजातिः छागजातिः त्रिजन्मनि ततो भवेत् मानवश्च नित्यरोगी दरिद्रकः भार्याहीनः बन्धुहीनः सन्तापी च ततः शुचि सामान्यद्रव्यचौरश्च याति नक्रमुखं च सः ताडितः यमदूतेन वसेत् तत्र अब्धकत्रयं ततो भवेत् सप्तजन्म गोपतिः व्याधिसंयुतः ततो भवेत् मानवश्च महारोगी ततः शुचि हन्ति गाश्च गजांश्चैव तुरगांश्च नागांस्तथा स याति गजदंशं च महापापी युगत्रयं ताडितः यमदूतेन नागदन्तेन सन्ततम् स भवेत् गजजातिश्च तुरगश्च त्रिजन्मनि गोजाति म्लेच्छजातिः च ततः शुद्धः भवेत् नरः जलं पिबन्तीं तृष्णां गां वारयति यः पुमान् नरकं गोमुख आकारं कृमितप्त उदक अन्वितं तत्र तिष्ठति सन्तप्तः यावत् मन्वन्तर अवधि ततः नरोऽपि गोहीनः महारोगी दरिद्रकः सप्तजन्म अन्त्यजातिश्च ततः शुद्धः भवेत् नरः गोहत्यां ब्रह्महत्यां च करोति हि अतिदेशिकीं यो हि गच्छति अगम्यां च यः स्त्रीहत्यां करोति च भिक्षुहत्यां महापापी भ्रूणहत्यां च भारते कुम्भीपाके वसेसोऽपि यावद् इन्द्राः चतुर्दश ताडितः यमदूतेन चूर्णमानश्च सन्ततं क्षणं पतति वह्नौ च क्षणं पतति कण्टके क्षणं पतेत्
तप्ततैले तप्तः येन क्षणं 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 च तप्तलोहे च क्षणं च तप्तताम्रके गृध्रः जन्मसहस्राणि शतजन्मानि सूकरः काकश्च सप्तजन्मानि सर्पश्च सप्तजन्मसु षष्टिवर्षसहस्राणि विष्ठायां जायते कृमिः नानाजन्मसु स वृषः ततः कुष्ठिदरिद्रकः। सावित्री उवाच विप्रहत्या च गोहत्या किंविदा च अतिदैशिकी का वा नृणाम् अगम्या च कः वा सन्ध्याविहीनकः आदीक्षितः पुमान् कः वा को वा तीर्थप्रतिग्रही द्विजः को वा स्वग्रामयाजी को वा विप्रः अथ देवलः शत्रूणां सूपकारश्च प्रमत्तः वृषलीपतिः एतेषां लक्षणं सर्वं वद वेदविदां वर। धर्मराजोवाच श्रीकृष्णे च तद् अर्चायाम् अन्येषां प्रकृतौ सति शिवे च शिवलिङ्गे च सूर्ये सूर्यमणौ तथा गणेशे वा अथ दुर्गायाम् एवं सर्वत्र सुन्दरी यः करोति भेदबुद्धिं ब्रह्महत्यां लभेत्तु सः स्वगुरौ स्व इष्टदेवे च जन्मदातरी मातरी करोति भेदबुद्धिम्यः ब्रह्महत्यां लभेतु सः वैष्णवेषु च भक्तेषु ब्राह्मणेषु इतरेषु च करोति भेदबुद्धिम्यः ब्रह्महत्यां लभेतु सः विप्रपाद उदके चैव शालग्राम उदके तथा करोति भेदबुद्धिम्यः ब्रह्महत्यां लभेतु सः शिवनैवेद्यके चैव हरिनैवेद्यके तथा करोति भेदबुद्धिम्यः ब्रह्महत्यां लभेतु सः सर्वेश्वरेश्वरे कृष्णे सर्वकारणकारणे सर्व आद्ये सर्वदेवानां सेव्ये सर्व अन्तरात्मने मायया अनेकरूपे वा अपि एकः एव निर्गुणे करोति ईशेन भेदं यः ब्रह्महत्यां लभेतु सः शक्तिभक्ते द्वेषबुद्धिं शक्तिशास्त्रे तथैव च द्वेषं यः कुरुते मर्त्यः ब्रह्महत्यां लभेतु सः पितृदेवार्चनं यः वा त्यजेत वेदनिरूपितं यः करोति निषिद्धं च ब्रह्महत्यां लभेतु सः यः निन्दति हृषीकेशं तन्मन्त्र उपासकं तथा पवित्राणां पवित्रं च ज्ञानानन्दं सनातनं प्रधानं वैष्णवानां च देवानां सेव्यमीश्वरं येन अर्चयन्ति निन्दन्ति ब्रह्महत्यां लभन्ति ते ये निन्दन्ति महादेवीं कारणब्रह्मरूपिणीं सर्वशक्तिस्वरूपां च प्रकृतिं सर्वमातरं सर्वदेवस्वरूपां च सर्वेषां वन्दितां सदा सर्वकारणरूपां च ब्रह्महत्यां लभन्ति ते कृष्णजन्माष्टमीं रामनवमीं च सुपुण्यदां शिवरात्रिं तथा च एकादशीं वारे रवेः तथा पंच पर्वाणि पुण्यानि येन कुर्वन्ति मानवाः लभन्ति ब्रह्महत्यां ते चाण्डाल अधिकपापिनः अम्बुवाच्यां भूखननं जलशौचादिकं च ये कुर्वन्ति भारते वर्षे ब्रह्महत्यां लभन्ति ते गुरुं च मातरं तातं साध्वीं भार्यां सुताम् अनिन्द्यां यः न पुष्णाति ब्रह्महत्यां लभेतु सः विवाहः यस्य न भवेत् न पश्यति सुतं तु यः हरिभक्तिविहीनः यः ब्रह्महत्यां लभेतु सः हरेः अनैवेद्यभोजी नित्यं विष्णुं च न पूजयेत् पुण्यं पार्थिवलिङ्गं च ब्रह्मः असौ प्रकीर्तितः गोप्रहारं प्रकुर्वन्तं दृष्ट्वा यः न निवारयेत् याति गोविप्रयोः मध्ये गोहत्यां तु लभेतु सः दण्डैः गोः ताडयेत् मूढः यः विप्रः वृषवाहनः दिने दिने गोवधं च लभते न अत्र संशयः ददाति गोभ्यः उच्छिष्टं भोजयेत् वृषवाहकं भुनक्ति वृषवाह अन्नं स गोहत्यां लभेत् ध्रुवं वृषलीपतिं याजयेत् यः भुङ्क्ते अन्नं तस्य यो नरः गोहत्या शतकं सहपि लभते न अत्र संशयः पादं ददाति वह्नौ यः गाश्च पादेन ताडयेत् गेहं विषेद् अदौथ अङ्घ्रिः स्नात्वा गोवधमाप्नुयात् यो भुङ्क्ते स्निग्धपादेन शेते स्निग्ध अङ्घ्रिरेव च सूर्योदये च यो भुङ्क्ते स गोहत्यां लभेत् ध्रुवम् अवीर अन्नं च यः भुङ्क्ते योनिजीवी अस्य च द्विजः यः त्रिसन्ध्याविहीनश्च गोहत्यां लभते च सः सर्वभर्तरी च देवे च भेदबुद्धिं करोति या कटुक्त्या ताडयेत् कान्तं सा गोहत्यां लभेत् ध्रुवं गोमार्गवर्जनं कृत्वा ददाति सस्यमेव वा तडागे वा तु दुर्गे वा
स गोहत्यां लभेत् ध्रुवम् प्रायश्चित्ते गोवधस्य यः करोति व्यतिक्रमं पुत्रलोभात् अथ अज्ञानात् स गोहत्यां लभेत् ध्रुवं राजके दैवके यत्नात् गोस्वामी गां न रक्षति दुःखं ददाति यः मूढः गोहत्यां स लभेत् ध्रुवं प्राणिनः लङ्घयेत् यः हि देवार्चम् अनलं जलं नैवेद्यं पुष्पमन्नं च स गोहत्यां लभेत् ध्रुवं शाश्वत नास्ति इति यः वादी मिथ्यावादी प्रतारकः देवद्वेषी गुरुद्वेषी स गोहत्यां लभेत् ध्रुवं देवता प्रतिमां दृष्ट्वा गुरुं वा ब्राह्मणं सति सम्भ्रमात् नमेत् यः हि स गोहत्यां लभेत् ध्रुवं न ददाति आशिषं कोपात् प्रणताय च यो द्विजः विद्यार्थिने च विद्यां च स गोहत्यां लभेत् ध्रुवं गोहत्या विप्रहत्या च कथिता आतिदेशिकी गम्यां स्त्रियं नृणामेव निबोध कथयामि ते स्वस्त्रीगम्या च सर्वेषाम् इति वेद अनुशासनम् अगम्या च तदन्याया च इति वेदविदः विदुः सामान्यं कथितं सर्वं विशेषं शृणुसुन्दरी अति अगम्या हि याश्च निबोध कथयामि ताः शूद्राणां विप्रपत्नी च विप्राणां शूद्रकामिनी अति अगम्या च निन्द्या च लोके वेदे पतिव्रते शूद्रश्च ब्राह्मणीं गत्वा ब्रह्महत्या शतं लभेत् तत्समं ब्राह्मणी चापि कुम्भी पाकं लभेत् ध्रुवं शूद्राणां विप्रपत्नी च विप्राणां शूद्रकामिनी यदि शूद्रां व्रजेत् विप्रः वृषलीपतिः एव स भ्रष्टः विप्रजातेश्च चाण्डालात् सः अधमः स्मृतः विष्ठासमश्च तत्पिण्डः मूत्रं तस्य च तर्पणं न पितॄणां सुराणां च तद्दत्तम् उपतिष्ठति कोटिजन्म अर्जितं पुण्यं तस्य अर्चा तपसा अर्जितं द्विजस्य वृषलीलोभात् नश्यति एव न संशयः ब्राह्मणश्च सुरापीतिः विड्भोजी वृषलीपतिः तप्तमुद्रादग्धदेहः तप्तशूल अंकितः तथा हरिवासरभोजी च कुम्भीपाकं व्रजेत् द्विजः गुरुपत्नीं राजपत्नीं सपत्नीं मातरं ध्रुवं सुतां पुत्रवधूं शुश्रूं सगर्भां भगिनीं सतीं सहोदरभ्रातृजायां मातुलानीं पितुः प्रसूं तत्स्वसारं भगिनीं भ्रातृकन्यकां शिष्यस्य पत्नीं च भागिनेयस्य कामिनीं भ्रातुः पुत्रप्रियां च एव अति अगम्या आह पद्मजः एताः कामेन कान्ताः यो व्रजेत् वै मानव अधमः स मातृगामी वेदेषु ब्रह्महत्या शतं व्रजेत् अकर्म अर्हः अपि असंस्पृश्यः लोके वेदे च निन्दितः स याति कुम्भीपाके स महापापी सुदुष्करे करोति अशुद्धां सन्ध्यां वा न सन्ध्यां वा करोति च त्रिसन्ध्यां वर्जयेत् यः वा सन्ध्याहीनश्च स द्विजः वैष्णवं च तथा शैवं शाक्तं सौरं च गाणपं यः अहङ्कारात् न गृह्णाति मन्त्रं सः अदीक्षितः स्मृतः प्रवाहम् अवधिं कृत्वा यावद् हस्तचतुष्टयं तत्र नारायणः स्वामी गङ्गा गर्भान्तरे वसेत् तत्र नारायणक्षेत्रे मृतः याति हरेपदं वाराणस्यां बदर्यां च गङ्गासागरसङ्गमे पुष्करे हरिहरक्षेत्रे प्रवासे कामरूपस्थले हरिद्वारे च केदारे तथा मातृपुरे अपि च सरस्वती नदी तीरे पुण्ये वृन्दावने वने गोदावर्यां च कौशिक्यां त्रिवेण्यां च हिमाचले येषु तीर्थेषु यः दानं प्रतिगृह्णाति कामतः स च तीर्थप्रतिग्राही कुम्भीपाके प्रयाति सः शूद्रसेवी शूद्रयाजी ग्रामयाजी इति कीर्तितः तथा देव उपजीवी च देवलः परिकीर्तितः शूद्रपाक उपजीवी यः सूपकार इति स्मृतः सन्ध्यापूजनहीनश्च प्रमत्तः पतितः स्मृतः उक्तं सर्वं मया भद्रे लक्षणं वृषलीपतेः एते महापातकिनः कुम्भीपाकं प्रयान्ति ते कुण्डानि अन्यानि ये यान्ति निबोध कथयामि ते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे नारायणनारदसंवादे सावित्री उपाख्याने नानाकर्म विपाकफलवर्णनं नाम
चतुस्त्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पञ्चत्रिंशोऽध्यायः। धर्मराज उवाच देवसेवां विना साध्वी न भवेत् कर्मकृन्थनं शुद्धकर्म शुद्धबीजं नरकश्च कुकर्मणाम् पुंश्चली अन्नं च यः भुङ्क्ते यः अस्यां गच्छेत् पतिव्रते स द्विजः कालसूत्रं च मृतः याति सुदुर्गमं शतवर्षं कालसूत्रे स्थिरीभूतः भवेद्ध्रुवं तत्र जन्मनि रोगी च ततः शुद्धः भवेद्विजः पतिव्रता च एकपतौ द्वितीये कुलटा स्मृता तृतीये दर्शनी ज्ञेया चतुर्थे पुंश्चली इत्यपि वेश्या च पंचमे षष्ठे पुङ्गी च सप्तमे अष्टमे तथा ऊर्ध्वं महावेश्या सा अस्पृश्या सर्वजातिषु यो द्विजः कुलटां गच्छेत् दर्शनीं पुंश्चलीम् अपि पुङ्गीं वेश्यां महावेश्यां मत्स्योदे याति निश्चितं शताब्दं कुलटागामी दृष्टागामी चतुर्गुणं षड्गुणं पुंश्चलीगामी वेश्यागामी गुणा अष्टकं पुङ्गीगामी दशगुणं वसेत् तत्र न संशयः महावेश्या कामुकश्च ततो दशगुणं वसेत् तत्रैव यातनां भुङ्क्ते यमदूतेन ताडितः तित्तिरीकुलटागामी दृष्टगामी च वायसः कोकिलः पुंश्चलीगामी वेश्यागामी वृकः स्मृतः पुङ्गीगामी सूकरश्च सप्तजन्मनि भारते महावेश्या प्रगामी च जायते शाल्मली तरुः यो भुङ्क्ते ज्ञानहीनश्च ग्रहणे चन्द्रसूर्ययोः अरुन्तुदं स याति एव अपि अन्नमान अब्धमेव च ततो भवेत् मानवश्चापि उदरे रोगपीडितः गुल्मयुक्तश्च काणश्च दन्तहीनः ततः शुचिः वाक्प्रदत्तां स्वकन्यां च यः अन्यस्मै प्रददाति च स वसेत् पांसकुण्डे च तद्भोजी शतवत्सरं तद्द्रव्यहारी यः साध्वी पांसुवेष्टे शताब्दकं निवसेत् शरशय्यायां मम दूतेन ताडितः भक्त्या न पूजयेत् विप्रः शिवलिङ्गं च पार्थिवं य स याति शूलिनः पापात् शूलप्रोतं सुदारुणं सित्वा शताब्दं तत्रैव श्वापदः सप्तजन्मसु ततो भवेत् देवलश्च सप्तजन्म ततः शुचि करोति कुण्डितं विप्रं यद् बिया कम्पते द्विजः प्रकम्पे वसेत् सो अपि विप्रलोम अब्दम् एव च विप्रलोम अब्दमेव च प्रकोपवदना कोपात् स्वामिनं या च पश्यति कटु उक्तिं तं प्रवदति स उल्मुखं संप्रयाति च प्रयाति हि उल्कां ददाति तद्वक्त्रे सततं मम किङ्करः दण्डेन ताडयेत् मूर्ध्नि तल्लोम अब्दप्रमाणकं तथो भवेत् मानवी च विधवा सप्तजन्मसु सा भुक्त्वा चैव वैधव्यं व्याधियुक्ता ततः शुचि या ब्राह्मणी शूद्रभोग्या च अन्धकूपे प्रयाति सा तप्तशौच उदके द्वान्ते तद् आहारी दिवानिशं निवसेत् अतिसन्तप्ता मम दूतेन ताडिता शौचोदके निमग्ना सा यावद् इन्द्राः चतुर्दश काकी जन्मसहस्राणि शतजन्मानि सूकरी शृगाली सप्तजन्मानि शतजन्मानि कुक्कुटी पारावती सप्तजन्म वानरी सप्तजन्मसु तथो भवे चाण्डाली सर्वभोग्या च भारते तथो भवे च रजकी यक्ष्मग्रस्ता च पुंश्चली ततः कुण्ठयुता तैलकारी शुद्धा भवेत् ततः निवसेत् वेदने वेश्या पुङ्गी च दण्डताडने पुङ्गी च दण्डताडने जलरन्ध्रे वसेत् वेश्या कुलटा देहचूर्णिके स्वैरिणी दलने चैव दृष्टा च शोषणे तथा निवसेत् यातनायुक्ताः मम दूतेन ताडिता विन्मूत्रभक्षा सततं यावत् मन्वन्तरं सति ततो भवेत् विट्कृमिश्च लक्षवर्षं ततः शुचिः ब्राह्मणः ब्राह्मणीं गच्छेत् क्षत्रियां वापि क्षत्रियः
वैश्यः वैश्यां च शूद्रां वा शूद्रश्चापि व्रजेत् यदि सवर्णपरदारैश्च कषायं यान्ति ते जनाः भुक्त्वा कषायतप्तोदं निवसेत् वा शत अब्दकं ततो विप्रः भवेत् शुद्धः ततो वै क्षत्रियादयः योषितश्चापि शुध्यन्ति इत्येवम् आह पितामहः क्षत्रियः ब्राह्मणीं गच्छेत् वैश्यः वापि पतिव्रते मातृगामी भवेत् सोऽपि शूर्पे च नरके वसेत् शूर्प आकारैश्च कृमिभिः ब्राह्मण्या सह भक्षितः प्रतप्तमूत्रभोजी च मम दूतेन ताडितः तत्रैव यातनां भुङ्क्ते यावद् इन्द्राः 14 सप्तजन्म वराहश्च चागलश्च ततः शुचिः करे धृत्वा तुलसी प्रतिज्ञां यो न पालयेत् मिथ्या वा शपथं कुर्यात् स च ज्वालामुखं व्रजेत् गङ्गातोयं करे कृत्वा प्रतिज्ञां यः न पालयेत् शिलां वा देवप्रतिमां स च ज्वालामुखं व्रजेत् दत्त्वा दक्षिणहस्तं च प्रतिज्ञां यो न पालयेत् स्थित्वा देवगेहे वापि स च ज्वालामुखं व्रजेत् देवगृहे वापि स च ज्वालामुखं व्रजेत् आस्पृश्य ब्राह्मणां गां च ज्वालावह्निं व्रजेत् द्विजः न पालयेत् प्रतिज्ञां च स च ज्वालामुखं व्रजेत् मित्रद्रोही कृतघ्नश्च यश्च विश्वासघातकः मिथ्यासाक्ष्यप्रदः चैव स च ज्वालामुखं व्रजेत् एते तत्र वसन्ति एव यावद् इन्द्राः 14 तथा अंगारप्रदग्धाः च मम दूतेन ताडिताः चाण्डालः तुलसीं स्पृष्ट्वा 7 जन्म ततः शुचिः म्लेच्छः गङ्गाजलस्पर्शी 5 जन्म ततः शुचिः शिलास्पर्शी विट्कृमिश्च 7 जन्मसु सुन्दरी अर्चास्पर्शी ब्रह्मकृमिः 7 जन्म ततः शुचिः दक्षहस्तप्रदाता च स्पर्शश्च 7 जन्मसु सर्पश्च 7 जन्मसु तथो भवेत् ब्रह्महीनः मानवश्च ततः शुचिः मिथ्यावादी देवगृहे देवलः 7 जन्मसु विप्रादिस्पर्शकारी च व्याघ्रजातिः भवेत् ध्रुवं तथो भवेत् च मूकः स बधिरश्च 3 जन्मनि भार्याहीनः बन्धुहीनः वंशहीनः ततः शुचिः मित्रद्रोही च नकुलः कृतघ्नश्चापि गण्डकः विश्वासघाती व्याघ्रश्च 7 जन्मसु भारते मिथ्यासाक्षी च वक्तव्ये मण्डूकः 7 जन्मसु पूर्वान् 7 अपरान् 7 पुरुषान् हन्ति च आत्मनः नित्यक्रियाविहीनश्च जडत्वेन युतः द्विजः यस्य अनास्था वेदवाक्ये मन्दं हसति सन्ततं व्रत उपवासहीनश्च सद्वाक्य परनिन्दकः धूम्र अन्धे च वसेत् सो अपि शताब्दं धूम्रभक्षकः जलजन्तुः भवेत् सः अपि 100 जन्मक्रमेण च ततो नानाप्रकारश्च मत्स्यजातिः ततः शुचिः यः करोति उपहासं च देवब्राह्मणयोः दने पातयित्वा स पुरुषान् 10 पूर्वान् 10 अपरान् सो अयं याति च धूम्रान्तं धूम्रद्वान्तसमन्वितं धूम्रक्लिष्टः धूम्रभोजी वसेत् तत्र चतुर्गुणं ततो मूषकजातिश्च 7 जन्मसु भारते ततो नानाविधाः पक्षिजातयः कृमिजातिभिः ततो नानाविधा वृक्षाः पशवश्च ततो नरः विप्रः दैवज्ञजीवी च वैद्यजीवी चिकित्सकः लोहादिव्यापारी रस आदि विक्रयी च यः स याति नागवेष्टं च नागैः वेष्टितमेव च वसेत् स लोममान अब्दं तत्र एव नागपाशितः ततः नानाविधाः पक्षिजातयश्च ततः नरः ततो भवेत् स गणकः वैद्यश्च 7 जन्मसु गोपश्च कर्मकारश्च रङ्गकारः ततः शुचिः प्रसिद्धानि च कुण्डानि कथितानि पतिव्रते
प्रसिद्धानि च कुण्डानि कथितानि पतिव्रते अन्यानि च अप्रसिद्धानि क्षुद्राणि सन्ति तत्र वै सन्ति पातकिनः तेषु स्वकर्म फलभोगिनः भ्रमन्ति नाना योनिं च किं भूयः श्रोतुमिच्छसि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां नवमस्कन्धे नानाकर्मविपाकफलकथनं नाम पञ्चत्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षट्त्रिंशोऽध्यायः। सावित्री उवाच धर्मराज महाभाग वेदवेदाङ्गपारग नानापुराण इतिहासे यत्सारं तत्प्रदर्शय। सर्वेषु सारभूतं यत् सर्व इष्टं सर्वसम्मतं कर्मच्छेदबीजरूपं प्रशस्तं सुखदं नृणां सर्वप्रदं च सर्वेषां सर्वमङ्गलकारणं भयं दुःखं न पश्यन्ति येन वै सर्वमानवाः कुण्डानि ते न पश्यन्ति तेषु नैव पतन्ति च न भवेत् येन जन्मादि तत्कर्म वद साम्प्रतं किम् अकाराणि कुण्डानि तानि वा निर्मितानि च केच केन एव रूपेण तत्र तिष्ठन्ति पापिनः स्वदेहे भस्मसात् भूते याति लोकान्तरं नरः केन देहेन वा भोगं करोति च शुभाशुभं सुचिरं क्लेशभोगेन कथं देहः न नश्यति देहः वा किं विदः ब्रह्मन् तन्मे व्याख्यातुमर्हसि। श्रीनारायण उवाच सावित्री वचनं श्रुत्वा धर्मराजः हरिं स्मरन् कथां कथितुम् आरेभे कर्मबन्धनिकृन्तनीं। धर्मराज उवाच वत्से चतुर्षु वेदेषु धर्मेषु संहितासु च पुराणेषु इतिहासेषु पाञ्चरात्र आदिकेषु च अन्येषु धर्मशास्त्रेषु वेदाङ्गेषु च सुव्रते सर्व इष्टं सारभूतं च पञ्चदेव अनुसेवनं जन्म मृत्यु जरा व्याधि शोक संतापनाशनं सर्वमङ्गलरूपं च परमानन्दकारणं कारणं सर्वसिद्धीनां नरकार्णवतारणं भक्तिवृक्ष अंकुरकरं कर्मवृक्ष निकृन्तनं विमोक्ष सोपानम् इदम् अविनाशपदं स्मृतं सालोक्य साष्टि सारूप्य सामीप्यादिप्रदं शुभम् कुण्डानि यमदूतैश्च रक्षितानि सदा शुभे न हि पश्यन्ति स्वप्ने च पञ्चदेव अर्चकाः नराः देवी भक्तिविहीना ये ते पश्यन्ति मम आलयं यान्ति ये हरितीर्थं वा श्रयन्ति हरिवासरं प्रणमन्ति हरिं नित्यं हरि अर्चां कल्पयन्ति च न यान्ति ते अपि घोरां च मम संयमनीं पुरीं। त्रिसन्धिपूताः विप्राश्च शुद्ध आचारसमन्विताः निवृत्तिं नैव लप्स्यन्ति देवी सेवां विना नराः स्वधर्मनिरत आचाराः स्वधर्मनिरताः तथा गच्छन्तः मृत्युलोकं च दुर्दृशा मम किङ्कराः भीताः शिव उपासकेभ्यः वैनतेयाद् इव उरगाः स्वदूतं पाशहस्तं च गच्छन्तं वारयामि अहम् यास्यन्ति ते च सर्वत्र हरिदास आश्रमं विना कृष्णमन्त्र उपासकात् च वैनतेयात् इव उरगाः देवी मंत्र उपासकानां नाम्नां चैव निकृन्तनं करोति नखलेखन्या चित्रगुप्तश्च भीतवत् मधुपर्कादिकं तेषां कुरुते च पुनः पुनः विलङ्घ्य ब्रह्मलोकं च लोकं गच्छन्ति ते सती दुरितानि च पश्यन्ति येषां संस्पर्शमात्रतः ते महाभाग्यवन्तः हि सहस्रकुलपावनाः यथा च प्रज्वलत् वह्नौ शुष्कानि च तृणानि च प्राप्नोति मोहः सम्मोहं तांश्च दृष्ट्वा च भीतवत् कामश्च कामिनं याति लोभक्रोधौ ततः सति मृत्यु प्रलीयते रोगाः जरा शोकः भयं तथा कालः शुभ अशुभं कर्म हर्षाः भोगाः तथैव च
ये ये न यान्ति तां पीडां कथिताः ते मया सति शृणु देहविवरणं कथयामि यथा आगमं पृथ्वी वायुः आकाशः तेजः तोयम् इति स्फुटम् देहिनां देहबीजं च सृष्टिविधौ परं पृथिव्यादि पञ्चभूतैः यः देहः निर्मितः भवेत् स कृत्रिमः नश्वरश्च भस्मसाच्च भवेत् इह बद्धः अङ्गुष्ठप्रमाणश्च यः जीवः पुरुषः कृतः बिभर्ति सूक्ष्मं देहं तं तद्रूपं भोगहेतवे स देहः न भवेत् भस्म ज्वलदग्नौ मम आलये जलेन नष्टः देही वा प्रहारे सुचिरं कृते न शस्त्रेण वा अस्त्रेण सुतीक्ष्णकण्टके तथा तप्तद्रवे तप्तलोहे तप्तपाषाण एव च प्रतप्तप्रतिमा आश्लेषे यत्पूर्वपतने अपि च न दग्धः न च भग्नः स भुङ्क्ते सन्तापम् एव च कथितः देहवृत्तान्तः कारणं च यथा आगमं कुण्डानां लक्षणं सर्वं बोधाय कथयामि ते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे नारायणनारदसंवादे देवपूजनात् सर्व अरिष्टनिवृत्तिवर्णनं नाम 36 सर्वं जगदम्बार्पणमस्तु। अतः 37 धर्मराज उवाच पूर्णम इन्दुमण्डल आकारं सर्वं कुण्डं च वर्तुलं निम्नं पाषाणभेदैश्च पाचितं बहुभिः सति न नश्वरं च आप्रलयं निर्मितं च ईश्वरैच्छया क्लेशदम्पातकानां च नानारूपं तद् आलयं ज्वलद् अङ्गाररूपं च शतहस्तशिखा अन्वितं परितः क्रोशमानं च वह्निकुण्डं प्रकीर्तितं महाशब्दं प्रकुर्वद्भिः पापिभिः परिपूरितं रक्षितं मम दूतैश्च ताडितैश्चापि सन्ततं प्रतप्त उदकपूर्णं च हिंस्रजन्तुसमन्वितं महाघोरं काकुशब्दं प्रहारेण दृढेन च क्रोश अर्धमानं तद् दूतैः ताडितैः मम पार्षदैः तप्तक्षार उदकैः पूर्णं पुनः काकैश्च सङ्कुलं पापिभिश्चैव क्रोशमानं भयानकं त्राहि इति शब्दं कुर्वद्भिः मम दूतैश्च ताडितैः प्रचलद्भिः अनाहारैः शुष्ककण्ठ ओष्ठतालुकैः बिड्भिः एव कृतं पूर्णं क्रोशमानं च कुत्सितम् अतिदुर्गन्धि संसक्तं व्याप्तं पापिभिः अन्वहं ताडितैः मम दूतैश्च तद् आहारैः सुदारुणैः रक्ष इति शब्दं कुर्वद्भिः तत्कीटैः एव भक्षितैः तप्तमूत्रद्रवैः पूर्णं मूत्रकीटैश्च सङ्कुलं युक्तं महापातकभिः तत्कीटैः भक्षितैः सदा गव्यूतिमानं द्वान्ताक्तं शब्दकृद्भिः च सन्ततं मद्दूतैः ताडितैः घोरैः शुष्ककण्ठ ओष्ठतालुकैः श्लेष्मपूर्णं प्रशमितं तत्कीटैश्च कीटैः पूरितं सदा तद्भोजिभिः पापिभिश्च वेष्टितैः सदा क्रोश अर्धं गरकुण्डं च गरभोजिभिः अन्वितं गरकीटैः भक्षितैश्च पापिभिः पूर्णमेव च ताडितैः मम दूतैश्च शब्दकृद्भिः च कम्पितैः सर्प आकारैः वज्रदंष्ट्रैः शुष्ककण्ठैः सुदारुणैः नेत्रयोः मलपूर्णं च क्रोश अर्धं कीटसंयुतं पापिभिः सङ्कुलं शश्वत् भ्रमद्भिः कीटभक्षितैः वसारसेन सम्पूर्णं क्रोशतुर्यं सुदुस्सहं तद्भोजिभिः पातिकिभिः मम दूतैश्च ताडितैः शक्रकुण्डं क्रोशमितं शुक्रकुण्ठं क्रोशमितं शुक्रकीटैश्च संयुतं पापिभिः सङ्कुलं शश्वत् द्रवद्भिः कीटभक्षितैः दुर्गन्धिरक्तपूर्णं च वापीमानं गभीरकं तद्भोजिभिः पापिभिश्च सङ्कुलं कीटभक्षितं पूर्णं नेत्र अश्रुभिः तप्तं बहुपापिभिः अन्वितं वापीतुर्यप्रमाणं च रुदद्भिः कीटभक्षितैः नृणां गात्रमलैः युक्तं तद्भक्षैः पापिभिः युतं ताडितैः मम दूतैश्च व्यग्रैश्च कीटभक्षितैः कर्णविट्परिपूर्णं च तद्भक्षैः पापिभिः वृतं वापीतुर्यप्रमाणं च ब्रुवद्भिः कीटभक्षितैः मज्जापूर्णं नराणां च
महादुर्गन्धिसंयुतं महापातकिभिः युक्तं वापि तुर्यप्रमाणकं परिपूर्णं स्निग्धमांसैः मम दूतैश्च ताडितैः पापिभिः सङ्कुलं चैव वापि मानं भयानकं कन्याविक्रियभिश्चैव तद्भक्षैः कीटभक्षितैः पाहि इति शब्दं कुर्वद्भिः त्रासितैः च भयानकैः वापि तुर्यप्रमाणं च नाकादिकचतुष्टयम् पापिभिः संयुतं शश्वत् मम दूतैश्च ताडितैः प्रतप्तताम्रकुण्डं च ताम्र उपरि उल्का अन्वितं ताम्राणां प्रतिमालक्षैः प्रतप्तैः व्यापृतं सदा प्रत्येकं प्रतिमा आश्लिष्टैः रुदद्भिः पापिभिः युतं गव्यूतिमानं विस्तीर्णं मम दूतैश्च ताडितैः प्रतप्तलोहदारं च ज्वलद् अङ्गारसंयुतं लोहानां प्रतिमाश्लिष्टैः रुदद्भिः पापिभिः युतं प्रत्येकं प्रतिमाश्लिष्टैः शश्वत्प्रज्वलितैः बिया रच्छ रच्छ इति शब्दं च कुर्वद्भिः दूतताडितैः महापातकिभिः युक्तं द्विगव्यूतिप्रमाणकं भयानकं द्वान्तयुक्तं लोहकुण्डं प्रकीर्तितं चर्मकुण्डं तप्तसुराकुण्डं वापि अर्धमेव च तद्भोजी पापिभिः व्याप्तं मम दूतैश्च ताडितैः अतः शाल्मलिकुण्डं च वृक्षकण्टकशोभितं लक्षपौरुषमानं च क्रोशमानं च दुःखदं धनुर्मानैः कण्टकैश्च सुतीक्ष्णैः परिवेष्टितं प्रत्येकं विद्धगात्रैश्च महापातिकिभिः युतं वृक्ष अग्रात् निपतद्भिः च मम दूतैश्च पातितैः जलं देहि इति शब्दं च कुर्वद्भिः शुष्कतालुकैः महाभिया अतिव्यग्रैश्च दण्डैः संभग्नमस्तकैः प्रचलद्भिः यथा तप्ततैलजीविभिः एव च विशोदैः तक्षकाणां च पूर्वं च क्रोशमानकं तद्वच्चैः पापिभिः युक्तं मम दूतैश्च ताडितैः प्रतप्ततैलपूर्णं च कीटादिपरिवर्जितं महापातकिभिः युक्तं दग्ध अङ्गारैश्च वेष्टितं काकुशब्दं प्रकुर्वद्भिः छलद्भिः दूतपीडितैः द्वान्तयुक्तं क्रोशमानं क्लेशदं च भयानकं शूल आकारैः सुतीक्ष्ण अग्रैः लोहशस्त्रैश्च वेष्टितं शस्त्रतल्पस्वरूपं च क्रोशतुर्यप्रमाणकं वेष्टितं तत्पातकिभिः कुन्तविद्धैश्च वेष्टितैः ताडितैः मम दूतैश्च शुष्ककण्ठोष्ठतालुकैः कीटैश्च शङ्कुप्रमितैः सर्पमानैः भयङ्करैः तीक्ष्णदन्तैश्च विकृतैः व्याप्तं द्वान्तयुतं सति महापातकिभिः युक्तं मम दूतैश्च ताडितैः दिगव्यूतिप्रमाणं च पूयकुण्डं प्रचक्षते तद्वच्चैः प्राणिभिः युक्तं मम दूतैश्च पीडितैः दूतैश्च ताडितैः तालवृक्षप्रमाणैश्च सर्पकोटिभिः आवृतं सर्पवेष्टित गात्रैश्च पापिभिः सर्पभक्षितैः सङ्कुलं शब्दकृद्भिश्च मम दूतैश्च ताडितैः कुण्डत्रयं मशादीनां पूर्णं च मशकादिभिः सर्वं क्रोश अर्धमानं च महापातकिभिः युतं हस्तपादादिबद्धैश्च क्षतज ओघेन लोहितैः हाहा इति शब्दं कुर्वद्भिः ताडितैः मम पार्षदैः वज्रवृश्चिकयोः कुण्डं ताभ्यां च परिपूरितं वापि अर्धं पापिभिः युक्तं वज्रवृश्चिकदंशितैः कुण्डत्रयं शरादीनां तैः एव परिपूरितं तैः विद्धैः पापिभिः युक्तं वापि अर्धं रक्तलोहितैः तप्ततोय उदकैः पूर्णं स द्वान्तं गोलकुण्डकं कीटैः शङ्कुसमानैश्च भक्षितैः पापिभिः युतं वापि अर्धमानं बीतैश्च पापिभिः कीटभक्षितैः रुदद्भिः क्रोशमानैश्च मम दूतैश्च ताडितैः अतिदुर्गन्धिसंयुक्तं दुःखदं पापिनां सदा दारुणैः विकृत आकारैः भक्षितं पापिभिः युतं वापि अर्धं परिपूर्णं च जलस्थैः नक्रकोटिभिः बिण्मूत्रश्लेक्ष्मभक्षैश्च संयुतं शतकोटिभिः काकैश्च विकृत आकारैः भक्षितैः पापिभिः युतं मन्थानकुण्डं बीजकुण्डं ताभ्यां पूर्णं धनुष्शतं भक्षितैः पापिभिः युक्तं शब्दकृद्भिश्च सन्ततं धनुष्शतं जीवयुक्तं पापिभिः सङ्कुलं सदा शब्दकृद्भिः वज्रदंष्ट्रैः सान्द्रद्वान्तमयं परं
वापि द्विगुणमानं च तप्तप्रस्तरनिर्मितं ज्वलदङ्गारसदृशं चलद्भिः पापिभिः युतं क्षरधार उपमैः तीक्ष्णैः पाषाणैः निर्मितं परं महापातकिभिः युक्तं लालाकुण्डं च लोहितैः क्रोशमात्रं च गम्भीरं मम दूतैश्च ताडितैः तप्त अञ्जन अञ्चल आकारैः परिपूर्णं धनुष्यतं चलद्भिः पापिभिः युक्तं मम दूतैश्च ताडितैः पूर्णं चूर्णद्रवैः क्रोशमानं पापिभिः अन्वितं तद्भोजिभिः दग्धैश्च मम दूतैश्च ताडितैः कुण्डं कुलालचक्रं च दूर्णमानं च सन्ततं सुतीक्ष्णं षोडशारं च चूर्णितैः पापिभिः युतं अतीव वक्रं निम्नं च दिवि गव्यूति प्रमाणकं कन्दराकारनिर्माणं तप्तोदैश्च समन्वितं महापातकिभिः युक्तं भक्षितैः जलजन्तुभिः जलद्भिः शब्दकृद्भिश्च द्वान्तयुक्तं भयानकम् कोटिभिः विकृत आकारैः कच्छपैश्च सुदारुणैः जलस्थैः संयुतं तैश्च भक्षितैः पापिभिः युतं ज्वालाकलापैः तेजोभिः निर्मितैः क्रोशमानकं शब्दकृद्भिः पातिकिभिः संयुतं क्लेशदं सदा क्रोशमानं च गम्भीरं तप्तभस्मभिः अन्वितं शश्वज्ज्वलद्भिः संयुक्तं पापिभिः भस्मभक्षितैः तप्तपाषाणलोहानां समूहैः परिपूरितैः पापिभिः दग्धगात्रैश्च युक्तं च शुष्कतालुकैः क्रोशमानं द्वान्तयुक्तं गम्भीरम् अतिदारुणं ताडितैश्च दग्धैश्च दग्धकुण्डं प्रकीर्तितम् अथो अतीव ऊर्मियुतं तोयं प्रतप्तक्षारसंयुतं सूचीमुख अस्त्रसंयुक्तं पापिरक्त ओगपूरितं 50 धनुः आयामं क्लेशदं सूचिकामुखं कस्यचित् जन्तुभेदस्य गोकाख्यस्य मुखाकृतिः कूपरूपं गभीरं च धनुर्विंशत् प्रमाणकं महापातकिनां चैव महत्क्लेशप्रदं परं तत्कीडभक्षितानां च नम्र आस्यानां च सन्ततं कुण्डं नक्रमुख आकारं धनुषोडशमानकं गम्भीरं कूपरूपं च पापिनां सङ्कुलं सदा धनुष्यदप्रमाणं च कीर्तितं गजदंशनं धनुत्रिंशत् प्रमाणं च कुण्डं च गोमुखाकृति पापिनां क्लेशदं शश्वत् गोमुखं परिकीर्तितं धनुत्रिंशत् प्रमाणं च कुण्डं च गोमुखाकृतिः आकृति पापिनां क्लेशदं शश्वत् गोमुखं परिकीर्तितं कालचक्रेण संयुक्तं भ्रममाणं भयानकं कुम्भ आकारं द्वान्तयुक्तं द्विगव्यूति प्रमाणकं लक्ष पौरुषमानं च गम्भीरं विस्तृतं सति कुत्रचित् तप्ततैलं च ताम्रादिकुण्डमेव च पापिनां च प्रदानैश्च मूर्छितैः कृमिभिः युतं परस्परं च नश्यद्भिः शब्दकृद्भिश्च सन्ततं ताडितैः यमदूतैश्च मुसलैः मुद्गरैः तथा गूर्णमानैः पतद्भिश्च मूर्छितैश्च क्षणं क्षणं पातितैः यमदूतैश्च रुदन्ति अस्मात् क्षणं पुनः यावन्तः पापिनः सन्ति सर्वकुण्डेषु सुन्दरी ततश्चतुर्गुणाः सन्ति कुम्भीपाके च दुःखदे रुचिरं वद्यमानाः ते भोगदेहाः न नश्वराः सर्वकुण्डप्रदानं च कुम्भीपाकं प्रकीर्तितं कालनिर्मितसूत्रेण निबद्धाः यत्र पापिनः उत्थापिताश्च दूतैश्च क्षणमेव निमज्जिताः निःश्वासबद्धाः सुचिरं तथा मोहं गताः पुनः अतीव क्लेशसंयुक्ताः देहभोगेन सुन्दरी तप्ततोययुक्तं च कालसूत्रं प्रकीर्तितम् अवटः कूपभेदश्च मत्स्योदः स उदाहृतः प्रतप्ततोयपूर्णं च 24 प्रमाणकं व्याप्तं महापातकिभिः व्यादग्ध अंगैश्च सन्ततं मद्दूतैः ताडितैः शश्वत् अवटोतं प्रकीर्तितं यत्र उदस्पर्शमात्रेण सर्वव्याधिश्च पापिनां भवेत् अकस्मात् पततां यस्मिन् कुण्डे धनुष्यते अरुन्तुदैः भक्षितैस्तु प्राणिभिः यच्च सङ्कुलं हाहा इति शब्दं कुर्वद्भिः तदेव अरुन्तुदं विदुः
तप्तपांसुभिः आकीर्णं जलद्भिः तुषदग्धकैः तद्वच्चैः पापिभिः युक्तं पांसुभोजैः धनुःशतं पातमात्रेण पापी च पाशेन वेष्टितः भवेत् क्रोशमात्रेण कुण्डं च तत् पाशवेष्टनं विदुः पातमात्रेण पापी च शूलेन वेष्टितः भवेत् धनुर्विंशत् प्रमाणं च शूलप्रोतं प्रकीर्तितम् पततां पापिनां यत्र भवेदेव प्रकम्पनम् अतीव हिमतोयाक्तं क्रोश अर्धं च प्रकम्पनम् ददति एव हि मेदूताः यत्र उल्काः पापिनां मुखे धनुर्विंशत् प्रमाणं तद् उल्काभिश्च सुसङ्कुलम् लज्ज पौरुषमानं च गम्भीरं च धनुष्शतं नानाप्रकारकृमिभिः संयुक्तं च भयानकम् अति अन्धकारव्याप्तं च कूप आकारं च वर्तुलं तद्वच्चैः पापिभिः युक्तं प्रणश्यद्भिः परस्परं तप्ततोयप्रदग्धैश्च ज्वलद्भिः कीटभक्षितैः द्वान्तेन चक्षुषा च अन्धैः अन्धकूपः प्रकीर्तितः नानाप्रकारशस्त्र ओगैः यत्र विद्धाश्च पापिनः धनुः विंशत् प्रमाणं च वेदनं तत्प्रकीर्तितम् दण्डेन ताडिता यत्र मम दूतैश्च पापिनः धनुषोडशमानं च तत्कुण्डं दण्डताडनं निरुद्धाश्च महाजालैः यथा मीनाश्च पापिनः धनुर्विंशत् प्रमाणं च जालरन्ध्रं प्रकीर्तितम् पततां पापिनां कुण्डे देहः चूर्णो भवेतिह लोहबन्दी निबद्धानां कोटिपौरुषमानकम् गम्भीरं द्वान्तसंयुक्तं धनुर्विंशत् प्रमाणकं मूर्छितानां जडानां च देहचूर्णं प्रकीर्तितम् दलिताः पापिनः यत्र मम दूतैश्च ताडिताः धनुषोडशमानं च तत्कुण्डं दलनं स्मृतं पतनेन एव पापी च शुष्ककण्ठ ओष्ठतालुकः बालुकासु च तप्तासु धनुर्विंशत् प्रमाणकम् शतपौरुषमानं च गम्भीरं द्वान्तसंयुतं शोषणं कुण्डम् एतद्धि पापिनां परदुःखदं नाना चर्म कषाय उदपूर्परिपूर्णं धनुष्शतं दुर्गन्धियुक्तं तद्वच्चैः प्राणिभिः सङ्कुलं कषं शूर्पाकारमुखं कुण्डं धनुष्द्वादशमानकं तप्तलोहबालुकाभिः पूर्णं पातकी संयुतं दुर्गन्धियुक्तं तद्वच्चैः पापिभिः सङ्कुलं सति शूर्पाकारमुखं कुण्डं धनुर्द्वादशमात्रकं प्रतप्तबालुकापूर्णं महापातकिभिः युतम् अन्तः अग्निशिखानां च ज्वालाव्याप्तमुखं सदा धनुर्विंशतिमात्रं च प्रमाणं यस्य सुन्दरी ज्वालाभिः दग्धगात्रैश्च पापिभिः व्याप्तमेव च महाक्लेशदं शश्वत्कुण्डं ज्वालामुखं स्मृतं पादमात्रात् यत्र पापी मूर्छितो वै नरो भवेत् तप्त इष्टकाभि अन्तरितं वापि अर्धं जिह्मकुण्डकं धूम अन्धकारसंयुक्तं धूम्रान्धैः पापिभिः युतं धनुष्शतं श्वासरन्ध्रैः धूम्र अन्धं परिकीर्तितं पातमात्रात् यत्र पापी नागैश्च वेष्टितः भवेत् धनुष्शतं नागपूर्णं तन्नागैः वेष्टितं भवेत् षडशीति च कुण्डानि मया उक्तानि निशामय लक्षणं चापि तेषां च किं भूयः श्रोतुमिच्छसि इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे नारायणनारदसंवादे नानानरककुण्डवर्णनं नाम 37 सर्वं जगदम्बार्पणमस्तु। अथ 38 सावित्री उवाच देवी भक्तिं देहि मह्यं साराणां चैव सारकं पुंसां मुक्तिद्वारबीजं नरक अर्णवतारकं कारणं मुक्तिसाराणां सर्व अशुभविनाशनं धारकं कर्मवृक्षाणां कृतपापवोगहारणं मुक्तिश्च कथिता अपि अस्ति किं वा तासां च लक्षणं देवी भक्तिभेदं निषेकस्य अपि खण्डनं तत्त्वज्ञानविहीनाः च स्त्रीजातिः विधिनिर्मिता किञ्चित् ज्ञानं सारभूतं वद वेदविदाम्बर सर्वदानं च यज्ञश्च तीर्थस्नानं व्रतं तपः
अज्ञानी ज्ञानदानस्य कलां न अर्हति षोडशीं पितुः शतगुणा माता गौरवे च इति निश्चितं मातुः शतगुणः पूज्यः ज्ञानदाता गुरुः प्रभो धर्मराज उवाच पूर्वं सर्वाः वरो दत्तः यस्ते मनसि वाञ्छितः अधुना शक्ति भक्तिस्ते वत्से भवतु मद्वरात् श्रोतुमिच्छसि कल्याणि श्रीदेवी गुणकीर्तनं वक्तॄणां पृच्छकानां च श्रोतॄणां कुलधारणं शेषः वक्त्रसहस्रेण न हि तद्वक्तुमईश्वरः मृत्युञ्जयः न क्षमश्च वक्तुं पञ्चमुखेन च दाता चतुर्णां वेदानां विधाता जगतामपि ब्रह्मा चतुर्मुखेन एव न अलं विष्णुश्च सर्ववित् कार्तिकेयः षण्मुखेन अपि वक्तुम् अलं ध्रुवं न गणेशः समर्थश्च योगीन्द्राणां गुरोः गुरु सारभूताश्च शास्त्राणां वेदाश्चत्वार एव च कलामात्रमिद्गुणानां न विदन्ति बुधाश्च ये सरस्वती जडीभूता न अलं तद्गुणवर्णने सनत्कुमारः धर्मश्च सनन्दनः सनातनः सरकः कपिलः सूर्यः ये अन्ये च ब्रह्मणसुताः विचक्षणाः न यद्वक्तुं किञ्च अन्ये जडबुद्धयः न यद्वक्तुं क्षमाः सिद्धाः मुनीन्द्राः योगिनः तथा के च अन्ये च वयं के वा श्रीदेव्या गुणवर्णने ध्यायन्ते यत्पादां पदाम्बोजं ब्रह्म विष्णु शिवादयः अतिसाध्यं स्वभक्तानां तद् अन्येषां सुदुर्लभं कश्चित् किञ्चित् विजानाति तद्गुणोत्कीर्तनं शुभम् अतिरिक्तं विजानाति ब्रह्मविशारदः ततो अतिरिक्तं जानाति गणेशः ज्ञानिनां गुरुः सर्व अतिरिक्तं जानाति सर्वज्ञः शम्भुरेव सः तस्मै दत्तं पुराज्ञानं कृष्णेन परमात्मना अतीव निर्जने अरण्ये गोलोके रासमण्डले तत्रैव कथितं किञ्चित् तद्गुणोत्कीर्तनं शुभं धर्मं च कथयामास शिवलोके शिवः स्वयं धर्मस्तु कथयामास भास्वते पृच्छते तथा याम् आराध्य मत्पितापि सम्प्राप तपसा सति पूर्वं स्वं विषयं च अहं न गृह्णामि प्रयत्नतः वैराग्ययुक्तः तपसे गन्तुमिच्छामि सुव्रते तदा मां कथयामास पिता तद्गुणकीर्तनं यथा आगमं तद्वदामि निबोध अतीव दुर्गमं तद्गुणं सा न जानाति तद् अन्यस्य च का कथा यथा आकाशः न जानाति स्व अन्तमेव वरानने सर्वात्मा सर्वभगवान् सर्वकारणकारणः सर्वेश्वरश्च सर्व आद्यः सर्ववित् परिपालकः नित्यरूपी नित्यदेही नित्यानन्दः निराकृतिः निरङ्कुशः निराशङ्कः निर्गुणश्च निरामयः निर्लिप्तः सर्वसाक्षी च सर्व आधारः परात्परः मायाविशिष्टः प्रकृतिः तद्विकाराश्च प्राकृताः स्वयं पुमांश्च प्रकृतिस्थौ अभिन्नौ परस्परं यथा वह्नेः तस्य शक्तिः न भिन्ना अस्ति एव कुत्रचित् सा इयं शक्तिः महामाया सच्चिदानन्दरूपिणी रूपं बिभर्ति अरूपा च भक्त अनुग्रहहेतवे गोपालसुन्दरी रूपं प्रथमं सा ससर्जः अतीव कमनीयं च सुन्दरं सुमनोहरं नवीन नीरदश्यामं किशोरं गोपवेशकं कन्दर्पकोटिलावण्यं लीलाधाममनोहरं शरत्मध्याह्नपद्मानां शोभामोचनलोचनं शरत्पार्वणकोटि इन्दुशोभा प्रच्छादन आननम् अमूल्यरत्न निर्माण नानाभूषणभूषितं सस्मितं शोभितं शश्वत् अमूल्य पीतवाससा परब्रह्मस्वरूपं च ज्वलन्तं ब्रह्मतेजसा सुखदृश्यं च शान्तं च राधाकान्तम् अनन्तकं गोपीभिः वीक्षमाणं च सस्मिताभिश्च सन्ततं रासमण्डलमध्यस्थं रत्नसिंहासनस्थितं वंशीं कोणन्तं द्विजं वनमालाविभूषितं कौस्तुभ मणीन्द्रेण शश्वद्वक्षस्थल उज्ज्वलं कुङ्कुम अगरु कस्तूरी चन्दन अर्चित विग्रहं चारुचम्पकमालाक्तं मालती माल्यमण्डितं चारुचन्द्रकशोभाढ्यं चूडा वङ्क्रिमराजितम् एवं भूतं च ध्यायन्ति भक्ताः भक्तिपरिप्लुताः यद्भयात् जगतां दाता विदत्ते सृष्टिमेव च
कर्मानुसारात् लिखितं करोति सर्वकर्मणां तपसां फलदाता च कर्मणां च यद् आज्ञया विष्णुः पाता च सर्वेषां यद्भयात् पाति सन्ततं कालाग्निरुद्रः संहर्ता सर्वविश्वेषु यद्भयात् शिवः मृत्युञ्जयश्चैव ज्ञानिनां च गुरोः गुरुः यज्ञानात् ज्ञानवानस्ति योगीशः ज्ञानविप्रभुः परमानन्दयुक्तश्च भक्तिवैराग्यसंयुतः यद्भयाद्वाति पवनः प्रवरः शीघ्रगामिनां तपनश्च प्रतपति यद्भयात् सन्ततं सति यद् आज्ञया वर्षति इन्द्रः मृत्युषु चरति जन्तुषु यद् आज्ञया दहेत् वह्निः जलमेवं सुशीतलं दिशो रक्षन्ति दिग्बालाः महाभीताः यदाज्ञया भ्रमन्ति राशिचक्राणि ग्रहाश्च यद्भयेन वच भयात् फलानि वृक्षाश्च पुष्यन्ति अपि च यद्भयात् यद् आज्ञां तु पुरस्कृत्य कालः काले हरेत् भयात् तथा जलस्थलस्थाश्च न जीवन्ति यद् आज्ञया अकाले न अहरेत् विद्धं रणेषु विषमेषु च दत्ते वायुः तोयराशिं तोयं कूर्मं तदाज्ञया कूर्मः अनन्तं स च क्षोणीं समुद्रान् सा च पर्वतान् सर्वा चैव क्षमारूपा नानारत्नं बिभर्ति या यतः सर्वाणि भूतानि स्थीयन्ते हन्ति तन्त्रं तत्र हि इन्द्र आयुश्चैव दिव्यानां युगानाम् एकसप्ततिः अष्टाविंशे शक्रपाते ब्रह्मणश्च दिवानिशम् एवं 30 दिनैः मासः द्वाभ्याम् आभ्यां ऋतुः स्मृतः ऋतुभिः षड्भिः एव अब्धं ब्रह्मणः वै वयः स्मृतं ब्रह्मणश्च निपाते च चक्षुः उन्मीलनं हरेः चक्षुः उन्मीलने तस्य लयं प्राकृतिकं विदुः प्रलये प्राकृते सर्वे देवाद्याश्च चराचराः लीना दाता विदाता च श्रीकृष्ण नाभिपङ्कजे विष्णुः क्षीरोदशायी च वैकुण्ठे यः चतुर्भुजः विलीना वामपार्श्वे च कृष्णस्य परमात्मनः यस्य ज्ञाने शिवः लीनः ज्ञान अधीशः सनातनः दुर्गायां विष्णुमायायां विलीनाः सर्वशक्तयः सा च कृष्णस्य बुद्धौ च बुद्धि अधिष्ठातृदेवता नारायण अंशस्कन्दश्च लीनः वक्षसि तस्य च श्रीकृष्ण अंशश्च तद्बाहौ देव अधीशः गणेश्वरः पद्म अंशाश्चैव पद्मायां सा राधायां च सुव्रते गोप्यश्चापि च तस्यां च सर्वाः च देवयोषितः कृष्णप्राण अधिदेवी सा तस्य प्राणेषु संस्थिता सावित्री च सरस्वत्यां वेदाः शास्त्राणि यानि च स्थिता वाणी च जिह्वायां यस्य च परमात्मनः गोलोकस्य च गोपाश्च विलीनाः तस्य लोमसु तत्प्राणेषु च सर्वेषां प्राणावाताहुताशनाः जठराग्नौ विलीनाश्च जलं तद् रसना अग्रतः वैष्णवाश्चरण अम्बोजे परमानन्दसंयुताः सारात् सारतराः भक्तिरसपीयूषपायिनः विराट् अंशाश्च महती लीनाः कृष्णे महाविराट् यस्य एव लोमकूपेषु विश्वानि निखिलानि च यस्य चक्षुष उन्मेषे प्राकृतः प्रलयः भवेत् चक्षुः उन्मीलने सृष्टिः यस्य एव पुनरेव सः यावत्कालः निमेषेण तावद् उन्मीलनेन च ब्रह्मणश्च शताब्दे च सृष्टेः सूत्रलयः पुनः ब्रह्मसृष्टिलयानां च संख्या नास्ति एव सुव्रते यथा भूरजसां चैव संख्यानां नैव विद्यते चक्षुर्निमेषे प्रलयः यस्य सर्वान्तरात्मनः उन्मीलने पुनः सृष्टिः भवेत् एव ईश्वर इच्छया स कृष्णः प्रलये तस्यां प्रकृतौ लीन एव हि एक एव च पराशक्तिः निर्गुणः परमः पुमान् सद्येव इदम् अग्रे आसीत् इति वेदविदः विदुः मूलप्रकृतिः अव्यक्ता अपि अव्याकृत पद अभिधा
चिद् अभिन्नत्वम् आपन्ना प्रलये सा एव तिष्ठति तद्गुणोत्कीर्तनं वक्तुं ब्रह्माण्डेषु च कः क्षमः मुक्तयश्च चतुर्वेदैः निरुक्ताश्च चतुर्विधाः तत्प्रधाना देवभक्तिः मुक्तेः अपि गरीयसी सालोक्यदा भवेत् एका तथा सारूप्यदा परा सामीप्यदा अथ निर्वाणप्रदा मुक्तिः चतुर्विधा भक्ताः ताः न हि वाञ्छन्ति विना तत्सेवनं विभोः शिवत्वम् अमरत्वं च ब्रह्मत्वं च अवहेलया जन्म मृत्यु जरा व्याधि भय शोकादिकं धनं दिव्यरूपधारणं च निर्वाणं मोक्षणं विदुः मुक्तिश्च सेवारहिता भक्तिः सेवाविवर्धिनी भक्ति मुक्तयोः अयं भेदः निषेकखण्डनं शृणु विदुः बुधाः निषेकं च भोगं च कृतकर्मणां तत्खण्डनं च शुभदं श्रीविभोः सेवनं परं तत्त्वज्ञानम् इदं साध्वी स्थिरं च लोकभेदयोः निर्विघ्नं शुभदं च उक्तं गच्छ वत्से यथा सुखम् इत्युक्त्वा सूर्यपुत्रश्च जीवयित्वा च तत्पतिं तस्य शुभ आशिषं दत्त्वा गमनं कर्तुम् उद्यतः दृष्ट्वा यमं च गच्छन्तं सा सावित्री प्रणम्य च रुरोधचरणौ धृत्वा साधुच्छेदेन दुःखिता सावित्री रोदनं श्रुत्वा यमश्चैव कृपानिधिः तामिति उवाच सन्तुष्टः स्वयं चैव रुरोधः धर्मराज उवाच लक्षवर्षं सुखं भुक्त्वा पुण्यक्षेत्रे च भारते अन्ते यास्यसि तल्लोकं यत्र देवी विराजते गत्वा च स्वगृहं भद्रे सावित्र्याश्च व्रतं कुरु 2-7 नारीणां मोक्षकारणं ज्येष्ठशुक्लचतुर्दश्यां सावित्र्याश्च व्रतं शुभं शुक्ल अष्टम्यां भाद्रपदे महालक्ष्म्या यथाव्रतं 2 व्रतं चैव प्रत्यादेयं शुचिस्मिते करोति भक्त्या या नारी सा याति च विभोः पदं प्रतिमङ्गलवारे च देवी मङ्गलदायिनीं प्रतिमासं शुक्लषष्ट्यां षष्ठी मङ्गलदायिनी तथा च आषाढसङ्क्रान्त्यां मनसां सर्वसिद्धिदां राधां रासे च कार्तिक्यां कृष्णप्राणा अधिकप्रियाम् उपोष्य शुक्ल अष्टम्यां च प्रतिमासं वरप्रदां विष्णुमायां भगवतीं दुर्गां दुर्गतिनाशिनीं प्रकृतिं जगदम्बां च पतिपुत्रवतीषु च पतिव्रतासु शुद्धासु यन्त्रेषु प्रतिमासु च या नारी पूजयेत् भक्त्या धनसन्तानहेतवे इहलोके सुखं भुक्त्वा याति अन्ते श्रीविभोः पदम् एवं देव्याः विभूतिश्च पूजयेत् साधकः अनिशम् सर्वकालं सर्वरूप संसेव्या परमेश्वरी न अतः परतरं किञ्चित् कृतकृत्यत्वदायकम् इत्युक्त्वा तां धर्मराजः जगाम निजमन्दिरं गृहीत्वा स्वामिनं सा च सावित्री च निज आलयं सावित्री सत्यवांश्चैव प्रययौ च यथागमम् अन्यांश्च कथयामास स्ववृत्तान्तं हि नारद सावित्री जनकः पुत्रान् सम्प्राप्तः प्रक्रमेण च श्वशुरः चक्षुषी राज्यं सा च पुत्रान् वरेण च लक्षवर्षं सुखं भुक्त्वा पुण्यक्षेत्रे च भारते जगाम स्वामिना सार्धं देवी लोकं पतिव्रता सवितुश्च अधिदेवी या मंत्र अधिष्ठातृदेवता सावित्री हि अपि वेदानां सावित्री तेन कीर्तिता इत्येवं कथितं वत्स सावित्री आख्यानमुत्तमम् जीवकर्म विपाकं च किं पुनः श्रोतुमिच्छसि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे नारायण नारद संवादे सावित्री उपाख्यान वर्णनं नाम 38 सर्वं जगदम्बार्पणमस्तु। अथ 39 नारद उवाच श्रीमूलप्रकृतेः देव्याः गायत्र्याः तु निराकृतेः सावित्री यमसंवादे श्रुतं वै निर्मलं यशः तद्गुणोत्कीर्तनं सत्यं मङ्गलानां च मङ्गलम् अधुना श्रोतुमिच्छामि लक्ष्मी उपाख्यानम् ईश्वर
केन आदौ पूजिता सा अपि किं भूता केन वा पुरा तद्गुणोत्कीर्तनं मह्यं वद वेदविदाम्बर। श्रीनारायण उवाच सृष्टेः आदौ पुरा ब्रह्मन् कृष्णस्य परमात्मनः देवी वाम अंशसम्भूता बभूव रासमण्डले अतीव सुन्दरी श्यामा न्यग्रोध परिमण्डिता यथा 12 वर्षीया शश्वत् सुस्थिर यौवना श्वेतचम्पकवर्णाभा सुखदृश्या मनोहरा शरत्पार्वणकोटि इन्दुप्रभा प्रच्छादन आनना शरन्मध्याह्नपद्मानां शोभा मोचनलोचना सा देवी द्विविधा भूता सह सर्वेश्वर इच्छया सूर्यरूपेण वर्णेन तेजसा वयसा त्विषा यशसा वाससा कृत्या भूषणेन गुणेन च स्मितेन वीक्षणेन एव प्रेम्णा वा अनुनयेन च तद्वाम अंशात् महालक्ष्मीः दक्षिण अंशाच्च राधिका राधा आदौ वरयामास द्विभुजं च परात्परम् महालक्ष्मीश्च तत्पश्चात् चकमे कमनीयकम् कृष्णः तद्गौरवेण एव द्विधा रूपः बभूवः दक्षिणा अंशश्च द्विभुजः वाम अंशश्च चतुर्भुजः चतुर्भुजाय द्विभुजः महालक्ष्मीं ददौ पुरा लक्ष्यते दृश्यते विश्वं स्निग्धदृष्ट्या यया अनिशं देवी भूता स महती महालक्ष्मीः च सा स्मृता राधाकान्तश्च द्विभुजः लक्ष्मीकान्तश्चतुर्भुजः शुद्धसत्त्वस्वरूपयाच्च गोपैः गोपीभिः आवृता चतुर्भुजश्च वैकुण्ठं प्रययौ पद्मयासः सर्व अंशेन समो तौ द्वौ कृष्णनारायणौ परौ महालक्ष्मीश्च योगेन नानारूपा बभूवसा वैकुण्ठे च महालक्ष्मीः परिपूर्णतमा रमा शुद्धसत्त्वस्वरूपा च सर्वसौभाग्यसंयुता प्रेम्णा सा च प्रधाना च सर्वासु रमणीषु च स्वर्गेषु स्वर्गलक्ष्मीश्च शक्रसम्पत्स्वरूपिणी पाताले नागलक्ष्मीश्च राजलक्ष्मीश्च राजसु गृहलक्ष्मीः गृहेषु एव गृहिणां च कलांशतः सम्पत्स्वरूपा गृहिणां सर्वमङ्गलमङ्गला गवां प्रसूतिः सुरभिः दक्षिणा यज्ञकामिनी क्षीरोदसिन्धुकन्या सा श्रीरूपा पद्मिनीषु च शोभास्वरूपा चन्द्रे च सूर्यमण्डलमण्डिता विभूषणेषु रत्नेषु फलेषु च जलेषु च नृपेषु नृपपत्नीषु दिव्यस्त्रीषु गृहेषु च सर्वसस्येषु वस्त्रेषु स्थानेषु संस्कृतेषु च प्रतिमासु च देवानां मङ्गलेषु घटेषु च माणिक्येषु च मुक्तासु माल्येषु च मनोहरा मणीन्द्रेषु च हीरेषु क्षीरेषु चन्दनेषु च वृक्षशाखासु रम्यासु नवमेघेषु वस्तुषु वैकुण्ठे पूजिता सा आदौ देवी नारायणेन च द्वितीये ब्रह्मणा भक्त्या तृतीये शङ्करेण च विष्णुना पूजिता सा च क्षीरोदे भारते मुने स्वायम्भुवेन मनुना मानवेन्द्रैश्च सर्वतः ऋषीन्द्रैश्च मुनीन्द्रैश्च सद्भिश्च गृहिभिः भवे गन्धर्वैश्चैव नागाद्यैः पातालेषु च पूजिता शुक्ल अष्टम्यां भाद्रपदे कृता पूजा च ब्रह्मणा भक्त्या च पक्षपर्यन्तं त्रिषु लोकेषु नारद चैत्रे पौषे च भाद्रे च पुण्ये मङ्गलवासरे विष्णुना पूजिता सा च त्रिषु लोकेषु भक्तितः वर्षा अन्ते पौषसङ्क्रान्त्यां माध्याम् आवाह्य मङ्गले मनुः तां पूजयामास सा भूता भुवनत्रये पूजिता सा महेन्द्रेण मङ्गलेन एव मङ्गला केदारेण एव नीलेन सुबलेन नलेन च ध्रुवेण उत्तानपादेन शक्रेण बलिना तथा कश्यपेन च दक्षेण कर्दमेन विवस्वता प्रियव्रतेन चन्द्रेण कुबेरेण एव वायुना यमेन वह्निना चैव वरुणेन एव पूजिता एवं सर्वत्र सर्वेषु पूजिता वन्दिता सदा सर्व ऐश्वर्य अधिदेवी सा सर्वसम्पत्स्वरूपिणी इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां नवमस्कन्धे लक्ष्मी उपाख्यानवर्णनं नाम 19चत्वारिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।
अथ चत्वारिंशोऽध्यायः। नारद उवाच नारायणप्रिया सा च परा वैकुण्ठवासिनी वैकुण्ठ अधिष्ठातृदेवी महालक्ष्मीः सनातनी कथं बभूव सा देवी पृथिव्यां सिन्धुकन्यका पुरा केन स्तुता आदौ सा तन्मे व्याख्यातुमर्हसि। श्रीनारायण उवाच पुरा दुर्वाससः शापात् भ्रष्टश्रीश पुरन्दरः बभूव देवसङ्गश्च मर्त्यलोके हि नारद लक्ष्मीः स्वर्गादिकं त्यक्त्वा रुष्टा परमदुःखिता गत्वा लीनात् वैकुण्ठे महालक्ष्मीश्च नारद तदा शोकात् ययुः सर्वे दुःखिताः ब्रह्मणः सभां ब्रह्माणं च पुरस्कृत्य ययुः वैकुण्ठमेव च वैकुण्ठे शरण आपन्नाः देवाः नारायणे परे अतीव दैन्ययुक्ताश्च शुष्ककण्ठ ओष्ठतालुकाः तदा लक्ष्मीश्च कलया पुराणपुरुष आज्ञया बभूव सिन्धुकन्या सा सर्वसम्पत्स्वरूपिणी तथा मथित्वा क्षीरोदं देवाः दैत्यगणैः सह सम्प्राप्ताश्च महालक्ष्मी विष्णुः तां च ददर्शः सुरादिभ्यः वरं दत्त्वा वनमालां च विष्णवे ददौ प्रसन्नवदना तुष्टा क्षीरोदशायिने। देवाश्चापि असुरग्रस्तं राज्यं प्रापुश्च नारद तां सम्पूज्य च सम्भूय सर्वत्र च निरापदः। नारद उवाच कथं शशाप दुर्वासा मुनिश्रेष्ठः कदाचन केन दोषेण वा ब्रह्मिष्ठः तत्त्ववित् पुरा ममन्तुः केन रूपेण जलधिं ते सुरादयः केन सोस्त्रेण वा देवी शक्रं साक्षात् बभूव सा को वा तयोश्च संवादः बभूव तद्वद प्रभो। श्रीनारायण उवाच मधुपानप्रमत्तश्च त्रैलोक्य अधिपतिः पुरा क्रीडां चकार रहसि रम्भया सह कामुकः कृत्वा क्रीडां तया सार्धं कामुख्या हृतमानसः तस्थौ तत्र महारण्ये काम उन्मथितमानसः कैलासशिखरे यान्तं वैकुण्ठात् ऋषिसत्तमं दुर्वाससं ददर्श इन्द्रः ज्वलन्तं ब्रह्मतेजसा ग्रीष्म मध्याह्न मार्ताण्ड सहस्रप्रभं ईश्वरं प्रातप्तकाञ्चन आकारं जटाभार महा उज्ज्वलं शुक्लयज्ञोपवीतं च क्षीरदण्डौ कमण्डलुं महा उज्ज्वलं च तिलकं बिभ्रन्दं च इन्दुसन्निभं समन्वितं शिष्यलक्षैः वेदाङ्गपारगैः दृष्ट्वा ननाम शिरसा सम्प्रमत्तः पुरन्दरः शिष्यवर्गं तदा भक्त्या तुष्टावच मुदान्वितं मुनिना च शिष्येण दत्ताः तस्मै शुभ आशिषः विष्णुदत्तं पारिजातपुष्पं च सुमनोहरं तत् जरारोग मृत्युघ्नं शोकघ्नं मोक्षकारकं शक्रः पुष्पं गृहीत्वा च प्रमत्तः राजसम्पदा पुष्पं स न्यस्तयामास तदा एव करिमस्तके हस्ति तत्स्पर्शनमात्रेण रूपेण च गुणेन च तेजसा वयसा अकस्मात् विष्णुतुल्यः बभूवः त्यक्त्वा शक्रं गजेन्द्रश्च जगाम घोरकाननं न शशाक महेन्द्रः तं रक्षितुं तेजसा मुने तत् पुष्पं त्यक्तवन्तं च दृष्ट्वा शक्रं मुनीश्वरः तम् उवाच महारुष्टः शशाप च रुषान्वितः मुनिरुवाच अरे श्रिया प्रमत्तः त्वं कथं मामवमन्यसे मद्दत्तपुष्पं दत्तं च गर्वेण करिमस्तके विष्णोः निवेदितं चैव नैवेद्यं वा फलं जलं प्राप्तिमात्रेण वक्तव्यं त्यागेन ब्रह्मः भवेत् भ्रष्टश्रीः भ्रष्टबुद्धिश्च पुरभ्रष्टः भवेत्तु सः यः त्यजेत् विष्णुनैवेद्यं वाग्येन उपस्थितं शुभं प्राप्तिमात्रेण यः भुङ्क्ते भक्तः विष्णुनिवेदितं पुंसां शतं समुद्धृत्य जीवन्मुक्तः स्वयं भवेत्। नैवेद्यं भोजनं कृत्वा नित्यं यः प्रणमेत् हरिं पूजये स्तौति वा भक्त्या स विष्णुसदृशः भवेत् तत्स्पर्शवायुना सद्यः तीर्थोगश्च विशुध्यति तत्पादरजसा मूटः सद्यः पूतावसुन्दरा पुंश्चली अन्नम् अवीर अन्नं शूद्र श्राद्ध अन्नमेव च यद् हरेः निवेद्यं च वृता मांसस्य भक्षणं शिवलिङ्गप्रदानं च यद्दत्तं शूद्रयाजिना चिकित्सकद्विज अन्नं च देवल अन्नं तथैव च कन्या विक्रियाणाम् अन्नं यद् अन्नं योनिजीविनाम् उच्छिष्ट अन्नं पर्युषितं सर्वभक्ष अवशेषितं शूद्रपति द्विजानां च
वृषवाह द्विज अन्नकम् अदीक्षितद्विजानां च यदन्नं शवदाहिनाम् अगम्यगामिनां चैव द्विजानाम् अन्नमेव च मित्रद्रुहां कृतज्ञानाम् अन्नं विश्वासघातिनां मिथ्यासाक्ष्यप्रद अन्नं च ब्राह्मण अन्नं तथैव च एते सर्वे विशुध्यन्ति विष्णोः नैवेद्यभक्षणात् श्वपचः चेत् विष्णुसेवी वंशानां कोटिम् उद्धरेत् हरेः अभक्तः मनुजः स्वं च रक्षितुमक्षमः अज्ञानात् यदि गृह्णाति विष्णोः निर्माल्यमेव च सप्तजन्म अर्जितात् पापात् मुच्यते न अत्र संशयः ज्ञात्वा भक्त्या च गृह्णाति विष्णोः नैवेद्यमेव च कोटिजन्म अर्जितपापात् मुच्यते निश्चितं हरे यस्मात् संस्थापितं पुष्पं गर्वेण करिमस्तके तस्माद् युष्मान् परित्यज्य यातु लक्ष्मीः हरेः पदं नारायणस्य भक्तः अहं न बिभेमि सुरात् विदेः कालात् मृत्योः जरातश्च कान् अन्यान् गणयामि च किं करिष्यति ते तात कश्यपश्च प्रजापतिः बृहस्पतिः गुरुश्चैव निःशङ्कस्य च मे हरे इदं पुष्पं यस्य मूर्ध्नि तस्य एव पूजनं परम् इति श्रुत्वा महेन्द्रश्च धृत्वा च चरणं मुनेः उच्चैः रुरोद शोकार्तः तम् उवाच भयाकुलः महेन्द्र उवाच दत्तः समुचितः शापः मह्यं माया अपहः प्रभो हृतां न याचे सम्पत्तिं किञ्चित् ज्ञानं च देहि मे ऐश्वर्यं विपदां बीजं ज्ञानप्रच्छन्नकारणं मुक्तिमार्गकुटारश्च भक्तेश्च व्यवदायकं मुनिर्वाच जन्म मृत्यु जराशोक रोगबीजाङ्कुरं परं सम्पत्तितिमिर अन्धश्च मुक्तिमार्गं न पश्यति सम्पत्मत्तः विमूढश्च सुरामत्तः स एव च बान्धवैः वेष्टितः सः अपि बन्धुत्वेन एव हे हरे सम्पत्तिमदमत्तश्च विषय अन्धश्च विह्वलः महाकामी राजसिक सत्त्वमार्गं न पश्यति द्विविधः विषय अन्धश्च राजसः तामसः स्मृतः अशास्त्रज्ञः तामसश्च शास्त्रज्ञः राजसः स्मृतः शास्त्रं च द्विविधं मार्गं दर्शयेत् सुरपुङ्गव प्रवृत्तिबीजम् एकं च निवृत्तेः कारणं परं चरन्ति जीविनश्च आदौ प्रवृत्तेः दुःखवर्त्मनि स्वच्छन्दं च प्रसन्नं च निर्विरोधं च सन्ततम् आयाति मधुनः लोभात् क्लेशेन सुखमानितः परिणामे नाशबीजे जन्म मृत्यु जराकरे अनेक जन्म पर्यन्तं कृत्वा च भ्रमणं मुदा स्वकर्मविहितायां च नाना योन्यां क्रमेण च ततश्च ईश अनुग्रहात् च सत्सङ्गं लभते च सः सहस्रेषु शतेषु एकः भवाब्धिपारकारणं साधुः तत्त्वप्रदीपेन मुक्तिमार्गं प्रदर्शयेत् तदा करोति यत्नं च जीवः बन्धनखण्डने अनेकजन्मयोगेन तपसा अनशनेन च तदा लभेत् मुक्तिमार्गं निर्विघ्नं सुखदं परम् इदं श्रुतं गुरोः वक्त्रात् यत् पृच्छसि पुरन्दर मुनेः तद्वचनं श्रुत्वा वीतरागः बभूव सः वैराग्यं वर्धयामास तस्य ब्रह्मन् दिने दिने मुनेः स्थानात् गृहं गत्वा स ददर्श अमरावतीं दैत्यैः असुरसङ्गैश्च समाकीर्णं भयाकुलां विषम उपप्लवं पुत्रबन्धुहीनं च कुत्रचित् पितृमातृकलत्र आदि विहीनाम् अतिचञ्चलां शत्रुग्रस्तां च तां दृष्ट्वा जगाम वाक्पतिं प्रति शक्रः मन्दाकिनीतीरे ददर्श गुरुमीश्वरं ध्यानमानं परं ब्रह्म गङ्गातोये स्थितं परं सूर्य अभिसम्मुखं पूर्वमुखं च विश्वतोमुखं स अश्रुनेत्रं पुलकिनं परमानन्दसंयुतं
वरिष्ठं च गरिष्ठं च धर्मिष्ठं श्रेष्ठसेविनं प्रेष्ठं च बन्धुवर्गाणाम् अतिश्रेष्ठं च ज्ञानिनां ज्येष्ठं च भ्रातृवर्गाणाम् अनिष्टं सुरवैरिणां दृष्ट्वा गुरुं जपन्तं च तत्र तस्थौ सुरेश्वरः प्रहारान्ते गुरुं दृष्ट्वा च उत्थितं प्रणनाम सः प्रणम्य चरणां भोजे रुरोध उच्चैः मुहुर्मुहुः वृत्तान्तं कथयामास ब्रह्मशापादिकं तथा पुनः वर उपलब्धिं च ज्ञानप्राप्तिं सुदुर्लभां वैरिग्रस्तां च स्वपुरीं क्रमेण एव सुरेश्वरः शिष्यस्य वचनं श्रुत्वा सुबुद्धिः वदतां वरः बृहस्पतिः उवाच इदं कोपसंरक्तलोचनः गुरुर्वाच श्रुतं सर्वं सुरश्रेष्ठ मा रोदीः वचनं शृणु न कातरः हि नीतिज्ञः विपत्तौ च कदाचन सम्पत्तिः वा विपत्तिः वा नश्वराः श्रमरूपिणी पूर्वस्य कर्म आयत्ता च स्वयं कर्ता तयोः अपि सर्वेषां च भवत्येव षट्जन्मनि जन्मनि चक्रनेमि क्रमेण एव तत्र का परिदेवना उक्तं हि स्वकृतं कर्म भुज्यते अखिल भारते शुभाशुभं च यत्किञ्चित् स्वकर्म फलभुक्पुमान् न अभुक्तं क्षीयते कर्म कल्पकोटिशतैरपि अवश्यमेव भोक्तव्यं कृतं कर्मं शुभाशुभम् इत्येवमुक्तं वेदे च कृष्णेन परमात्मना सामवेदोक्तशाखायां सम्बोध्य कमलोद्भवं जन्मभोग अवशेषे च सर्वेषां कृतकर्मणाम् अनुरूपं हि तेषां च भारते अन्यत्र चैव हि कर्मणा ब्रह्मशापं च कर्मणा च शुभ आशिषम् कर्मणा च महालक्ष्मीं लभे दैन्यं च कर्मणा कोटिजन्म अर्जितं कर्म जीवानाम् अनुगच्छति न हि त्यजेत् विना भोगं तच्छाया इव पुरन्दर कालभेदे देशभेदे पात्रभेदे च कर्मणां न्यून अधिकभावो अपि भवेत् एव हि कर्मणा वस्तुदानेन वस्तूनां समं पुण्यं दिने दिनभेदे कोटिगुणम् असंख्यं वा ततो अधिकं समे देशे च वस्तूनां दाने पुण्यं समं सुर देशभेदे कोटिगुणम् असंख्यं वा ततो अधिकं समे पात्रे समं पुण्यं वस्तूनां कर्तुरेव च पात्रभेदे शतगुणम् असंख्यं वा ततो अधिकं यथा फलन्ति सस्यानि न्यूनानि अपि अधिकानि च कर्षकाणां क्षेत्रभेदे पात्रभेदे फलं तथा सामान्यदिवसे विप्रदानं समफलं भवेत् अमायां रविसंक्रान्त्यां फलं शतगुणं भवेत् चातुर्मास्यां पौर्णमास्याम् अनन्तं फलमेव च ग्रहेण शशिनः कोटिगुणं च फलमेव च सूर्यस्य ग्रहणे वापि ततो दशगुणं भवेत् अक्षयं तद् असंख्यं फलमुच्यते एवम् अन्यत्र पुण्याहे फल आधिक्यं भवेत् इति यथा दाने तथा स्नाने जपे अन्यपुण्यकर्मसु एवं सर्वत्र बोद्धव्यं नराणां कर्मणं फलं यथा दण्डेन चक्रेण शरावेण भ्रमेण च कुम्भं निर्माता कुम्भकारः मृदा बुद्धि तथा एव कर्मसूत्रेण फलं दाता ददाति च यस्य आज्ञया सृष्टमिदं तं च नारायणं भज स विधाता विधातुश्च पातुः पाता जगत्त्रये सृष्टुः सृष्टा च संहर्तुः संहर्ता कालकालकः महाविपत्तौ संसारे यः स्मरेत् मधुसूदनं विपत्तौ तस्य सम्पत्तिः भवेत् इत्याह शङ्करः इत्येवमुक्त्वा तत्त्वज्ञः समालिङ्ग्य सुरेश्वरं दत्त्वा शुभ आशिषं च इष्टं बोधयामास नारद इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रनामसंहितायां नवमस्कन्धे लक्ष्मी उत्पत्तिवर्णनं नाम 40 सर्वं जगदम्बार्पणमस्तु।